कृष्णे स्थिता विद्यास्वरूपांतां शारदां प्रणमाम्यहम्। श्री गुरुभ्यो नमः। उपस्थितान् विदुषः अद्यतनः पाठः आरभ्यते। पुनः वक्तव्य माइक मध्ये। कारिकायां वा शब्दः विकल्पार्थकः कथं न संभवति इति। कारिकायां विकल्पार्थकत्वेन वा शब्दः उपात्तः अस्ति किम्? आम् तथा दृष्टमासीत्। अस्तु ज्ञापय। विकल्पः यदा द्वौ पदार्थौ भवतः तदा एव विकल्पः। एवं खलु? विकल्पयुक्त इत्युक्ते व्याकरणशास्त्रे नवेति विभाषा, निषेधविकल्पयोः विभाषा संज्ञा भवति खलु। तर्हि यत्र विभाषया कार्यं भवति तत्र निषेधः विकल्पश्च इति द्वौ पदार्थौ निश्चित रूपेण भवतः। एवं खलु? यदि एक एव पदार्थः वर्तते एवं अनुमन्यताम्, भवतां पार्श्वे रसः वर्तते भवतां समक्षम् अथ च दुग्धं वर्तते, तदा भवतां सखा विकल्पयितुं शक्नोति, भो मित्र दुग्धं पिबतु रसं वा पिबतु। एवं खलु? एवम् अनुमन्यतां यत् केवलं रस एव वर्तते तदा विकल्पः संभवति। कुतः? यतो हि एक एव पदार्थः वर्तते चेत् विकल्पः न संभवति। अत्र संबंधः शक्तिरेव वा, एवं कारिका वर्तते खलु? आश्रयोरब्धिरुद्देश्यः संबंधः शक्तिरेव वा। तर्हि कारक विषये द्वौ पक्षौ अस्तः, एकः शक्तिमत् कारकम्, द्वितीयः शक्तिः कारकम्।
अग्रे बहुभिः युक्तिभिः भाष्य प्रामाण्येन च शक्तिमत् कारकं अयं पक्षः निरस्तः वर्तते। कुतः शक्तिमत् कारकं इति पक्षे एव द्वितीया विभक्तेः आश्रयः अर्थः भवति एवं खलु। तर्हि इदानीं पश्यन्तु, यदा शक्तिमत् कारकं इत्यमुं पक्षं आदाय ग्रंथकारः व्याख्याति तदा द्वितीया विभक्तेः आश्रये शक्तिः वर्तते एवं खलु। तत्र कः न्यायः दर्शितः? अनन्यलभ्यो हि शब्दार्थः इति न्यायः। अग्रे काचित् क्रिया वर्तते, गच्छति, गच्छति क्रिया अस्ति। इदानीं शक्तिमत् कारकम् इति पक्षे अम् शब्दस्य कः अर्थः? आश्रयः एवं खलु। अत्र प्रकृत्यर्थान्वित स्वार्थबोधकत्वं प्रत्ययानां इति कश्चन नियमः अस्ति। तर्हि यदि शाब्दबोधः वर्णनीयश्चेत् अम् विभक्तेः या प्रकृतिः ग्राम इति, तदर्थः ग्रामः, तस्य अमर्थ आश्रये अन्वयः वक्तव्यः। केन सम्बन्धेन? अभेदसम्बन्धेन एवं खलु। एवमेव प्रक्रिया वर्तते, अभेदसम्बन्धेन अन्वयः। ग्रामाभिन्नः आश्रयः इति ग्रामम् इत्यस्य अर्थस्य एवं खलु। अवगतम्? अत्र अनयोर्मध्ये अभेदः वर्तते। तर्हि यदि अयं पदार्थः ग्रामशब्देन लभ्यश्चेत् एतत् पदार्थ अभिन्नः आश्रयः ग्रामशब्देन लभ्यः न वा? एवं, तव नाम किम् अस्ति? विद्वान् प्रलयः। द्वयोर्मध्ये अभेदः वर्तते खलु। यदि चक्षुषा प्रलयः दृष्टः तर्हि तद् अभिन्नः विद्वान् चक्षुषा दृष्टो न वा? अत्र विप्रतिपत्तिः वर्तते। तर्हि ग्रामशब्देन यदि ग्रामपदार्थः लब्धः तर्हि एतत् ग्रामपदार्थाभिन्नः आश्रयः ग्रामशब्देन लभ्यः अस्ति न वा? अस्ति। तर्हि अयम् आश्रयः अपि अनन्यलभ्यः न जातः, अतः आश्रये द्वितीया विभक्तेः शक्तिः कल्पयितुं न शक्यते इति शक्तिः कारकम् इति ग्रन्थस्य अवतरणिकायां स्वयमेव कौण्डभट्टः निरूपयिष्यति। इदम् एकं। तस्मात् आश्रये शक्तिः अयं पक्षः शक्तिमत्कारकम् इति पक्षे एव वर्तते, किन्तु आश्रयः अपि अनन्यलभ्यः न भवति। अन्य इत्युक्ते द्वितीया विभक्तेः या प्रकृतिः, तया प्रकृत्या एव आश्रयः लब्धः, यतोहि प्रकृत्यर्थ अमर्थ आश्रयोर्मध्ये अभेदसम्बन्धः वर्तते। तस्मात् आश्रयस्यापि अनन्यलभ्यत्वाभावेन आश्रये शक्तिः वक्तुं न शक्यते एवं खलु। इदानीं यदा कर्मत्वं द्वितीया विभक्तेः अर्थः उच्यते तदा इदानीं ग्रामशब्देन ग्रामत्वविशिष्ट ग्रामस्यैव बोधः, न तु ग्रामशब्दस्य
कर्मत्वे शक्ति ही न बोधिता वर्तते न वा शक्ति ग्रहः अस्माभिः कृतो वर्तते। ग्राम शब्दः साला समुदाय परः एवं खलु। तर्हि ग्राम शब्दस्य कुत्र शक्तिः वर्तते इत्युक्ते साला समुदाये, ग्रामत्वावच्छिन्न शाला समुदाये ग्राम शब्दस्य शक्तिः, कर्मत्वे शक्तिः अस्ति। अतः द्वितीया विभक्तेः अर्थः कर्मत्वं शक्तिः इति शक्तिरेव कारकम्। इयम् अस्ति युक्तिः। भाष्य प्रामाण्यमपि वर्तते। सप्तमी पंचम्यौ कारक मध्ये इति सूत्रे भाष्ये भगवता भाष्यकृता शक्तिमत् कारकम् इत्यस्मिन् पक्षे दोषः दत्तः। तदनन्तरं इष्ट प्रयोग सिद्ध्यर्थं शक्ति कारकं अयं पक्षः भाष्यकारेण स्वीकृतो वर्तते। कस्य इष्ट प्रयोगस्य सिद्धिः न भवति इति अग्रे मूलग्रन्थे एव स्वयं कौण्डभट्टः व्याख्यास्यति। अतः तत्रत्यः विषयः अत्र नोच्यते। केवलं एवं मनसि धर्तव्यं यत् शक्तिमत् कारकं अयं पक्षः युक्तिभिः अथ च भाष्य प्रामाण्येन निराकृतो वर्तते। तर्हि अयं पक्षः गतः। कः पक्षः स्थितः तत्र? अत्र यः एव शब्दः वर्तते अनेन एव शब्देन शक्तिमत् कारकम् इत्यस्य व्यावृत्तिः जाता, व्यवच्छेदः जातः एवं खलु। तर्हि कः पक्षः स्थितः? अधुना वा इत्यस्य विकल्पार्थकत्वं न सम्भवति यतोहि एक एव पदार्थः अवशिष्टः वर्तते एवं खलु। तस्मात् वा इत्यस्य अर्थः, वा शब्दः निपातः वर्तते। निपतन्ति अनेकेषु उच्चावचेषु अर्थेषु एते निपाताः इति निरुक्तकाराः वदन्ति। निपतन्ति अनेकेषु उच्चावचेषु अर्थेषु एते निपाताः एवं खलु। अतः इदानीं वा शब्दस्य अर्थः, वा इत्युक्ते वस्तुतः, क्वचित् वाकारः अनास्थायामपि भवति, वाकारः अनास्थायां क्वचित् भवति, क्वचित् वाकारः विकल्पार्थकः भवति। अत्रत्यः वा शब्दः यतः निपातसंज्ञकः अतः वा इत्यस्य वस्तुतः अयम् अर्थः। तथा सति वस्तुतः सिद्धान्ते शक्तिः एव कारकम्, शक्ति एव यथायथं विभक्त्यर्थः वर्तते। अवगतम्? आश्रयोवधि उद्देश्य संबंधः इति समुदायः विभक्त्यर्थः अथवा केवल शक्तिः विभक्त्यर्थः इति पक्षद्वयं सम्भवति न? इदानीं समुदायः इत्युक्ते कस्याश्चिदपि विभक्तेः अर्थः समुदायः नास्ति खलु। विशिष्य कतरद् भविष्यति एकैकं विभक्तेः अर्थः आश्रयः यथायथम्। अत एव यथायथम् इत्युक्ते सर्वस्याः विभक्तेः आश्रयः अर्थः न, अपितु कासाञ्चित् विभक्तीनाम् आश्रयः अर्थः, कस्याश्चित् विभक्तेः अवधि अर्थः, कस्याश्चित् विभक्तेः उद्देश्यम् अर्थः, कस्याश्चित् विभक्तेः सम्बन्धः अर्थः। एवमेव वस्तुस्थितिः वर्तते खलु। अन्यतरत् विभक्त्यर्थः पुनः शक्ति विभक्त्यर्थः इति पक्षद्वयं सम्भवति। तत्र शक्ति पक्षद्वयं लभ्यते चेत् वायित्यस्य विकल्पार्थकत्वं वक्तुं शक्यते। तदेव इदानीं पक्षद्वयं कदा लभ्येत? यदा एव कारः न स्यात् तदा। अत्र कारिकायाम् एव कारः अपि अस्ति खलु। एव कारेण केवलशक्तिः स्वीक्रियते। केवलशक्ति इत्युक्ते व्यवच्छेदः कस्य कृतः? समुदायात्। समुदायान्यतरत्वम् आश्रये आगच्छति, समुदायान्यतरत्वम् आश्रये आगच्छति, परन्तु शक्तौ एवकार प्रदानेन केवलाशक्ति इति स्वीक्रियते। केवलाशक्ति इत्युक्ते केवलशब्दस्य कुत्र प्रयोगः? यत्र
तदतिरिक्तः कश्चन पदार्थः न भवति तदा एव तदतिरिक्तः अंतर्भावः नास्ति इति किम किम आश्रयादि समुदाये तस्य अंतर्भावः नास्ति इति द्योतनाय एवकारः आश्रयादि समुदायेषु अंतर्भावः नास्ति इत्युक्ते यथा समुदायः आश्रय पर्यन्तं गृहीतः तद्वत् शक्ति पर्यन्तं अपि समुदायः ग्रहितुं शक्यते तर्हि समुदायेषु अंतर्भावः शक्तेरपि अस्ति खलु विभक्त्यर्थ समुदायेषु शक्ति इदानीं एतेषु सर्वेषु पदार्थेषु अनुगमकः कश्चन एकः धर्मः विभक्त्यर्थत्वम् अस्ति खलु तर्हि विभक्त्यर्थत्वं वर्तते चेत् सम्बन्धपर्यन्तम् एव अयं समुदायः ग्राह्यः शक्तिपर्यन्तं सः समुदायः न ग्राह्यः तत्र का वाच्यो युक्तिः यतो हि विभक्त्यर्थत्वं सम्बन्धपर्यन्तं कुतः भवद्भिः समुदायः गृहीतः यतो हि आश्रये अवधौ उद्देश्ये सम्बन्धे कश्चन एकः अनुगमकः धर्मः वर्तते विभक्त्यर्थत्वम् एवं खलु तद्वत् शक्तौ अपि अस्ति खलु तर्हि विभक्त्यर्थसमुदायेषु शक्तेरपि अन्तर्भावः भवदुक्तरीत्या सम्भवत्येव इदानीम् एव कारेण व्यवच्छेदः करणीयः कस्यचित् व्यावृत्तिः कस्यचित् पदार्थस्य व्यावृत्तिः करणीया एव कारेण यदि शक्तिमत्कारकम् इत्यस्य व्यावृत्तिः क्रियते तदा केवलं शक्तिः कारकम् अयम् एव पक्षः स्थितो भवति तदानीं वा शब्दस्य विकल्पार्थकत्वं न सम्भवति अपि तु वा इत्यस्य वस्तुतः सिद्धान्ते शक्तिरेव कारकम् कस्यश्चित् एकस्याः विभक्तेः अर्थद्वयं सम्भवति आश्रयः अवधि एवम् अर्थद्वयम् एतेषु अर्थेषु कस्याश्चित् विभक्तेः इत्युक्ते अर्थद्वयं न न न न सम्भवति एकस्य यथा चतुर्थ्याः केवलम् उद्देश्यमेव अर्थः द्वितीयायाः यद्यपि द्वितीया तृतीया सप्तमी विभक्तीनाम् आश्रयः अर्थः तिसृणां विभक्तीनाम् आश्रयः अर्थः इत्युक्तं वर्तते किन्तु द्वितीया विभक्त्यर्थः आश्रयः भिन्नः तृतीया विभक्त्यर्थः आश्रयः भिन्नः सप्तमी विभक्त्यर्थः आश्रयः भिन्नः तत्र भेदनियामकः पदार्थः कः अस्ति इति स्वयमेव सप्तम्यर्थनिरूपणावसरे ग्रन्थीकृता वक्ष्यते पक्षद्वयं यदि अत्र स्वीक्रियते तर्हि का क्षति इति प्रश्नः यथा लौकिकोदाहरणे दशछात्राः सन्ति तत्र प्रश्नः एतौ द्वौ गच्छतः उत राम एव गच्छति तर्हि तत्रापि पक्षद्वयं राम एव गच्छति पुनः एव कारस्य यदि प्रयोगः क्रियते चेत् विकल्पार्थकत्वं न सम्भवति नाम एते सर्वे मिलित्वा मिलित्वा गच्छन्ति वा उत रामः गच्छति तदा विकल्पार्थकत्वं सम्भवति अत्रापि रामः एकः पदार्थः एवञ्च रामातिरिक्त छात्रघटितः समुदायरूपः अपरः पदार्थः तर्हि द्वौ पदार्थौ स्तः तत्र विकल्पः सम्भवति किन्तु अत्र कारिकायाम् एव कारः प्रदत्तः वर्तते अनेन एव कारेण व्यावृत्तिः कस्यचित् पदार्थस्य करणीया खलु यदि द्वौ एव पदार्थौ स्तः शक्तिमत्कारकं शक्तिः कारकं यदि एव कारेण शक्तिमत्कारकम् इत्यस्य व्यावृत्तिः यदि कृता चेत् कः पक्षः अवशिष्टः तद् लौकिक उदाहरणात् अस्य भेदः कः अस्ति लौकिकोदाहरणे द्वौ पदार्थौ स्तः अत्र तु अत्रापि सर्वेषु अनुगततया छात्रत्वम् अस्ति अत्रापि सर्वेषु विभक्त्यर्थत्वं वर्तते अतः यदि एव लौकिक उदाहरणे अपि एव कारः प्रयो दश छात्राः वर्तन्ते तेषु राम एव गच्छति इदानीम् एव कारेण रामातिरिक्तानां नवानां छात्राणां व्यावृत्तिः तदा विकल्पः न सम्भवति उत्तम एव प्रश्नं करिष्यति तर्हि अन्येषाम् अवसरः भवति खलु कुतः एक एव पदार्थः वर्तते यदि भवन्तौ द्वौ स्तः तदा उत्तममहोदयः अयं महोदयो वा प्रश्नं करिष्यतः एवं वक्तुं शक्यते किन्तु यदा एक एव उत्तममहोदय एव वर्तते तदा विकल्पः सम्भवति नूनं यदि प्रश्नः करणीय एव कक्षायां तर्हि उत्तम महोदय एव प्रश्नं करिष्यति एवं खलु अतः एव शब्दस्य अत्र
यदि अन्य योग व्यवच्छेदार्थकत्व अथवा एवं अनुमन्यता विकल्प यदि कृतश्चेत एव कारेण कस्य व्यावृत्ति आश्रयस्य व्यावृत्ति कर्तुं न शक्यते। अवधेः व्यावृत्ति आश्रयस्य यदि व्यावृत्ति चेत आश्रयः विभक्त्यर्थः न इति वक्तव्य तथा संभवति न संभवति। शक्तिमत् कारकं विभक्त्यर्थः न सिद्धान्ते इति संभवति। तस्मात् एक एव पक्षः अवशिष्टः शक्तिः कारकम्। अतः वा इत्यस्य अर्थः वस्तुतः सिद्धान्ते। अयम् अर्थः समीचीनतया मम प्रतिभाति। वा शब्दस्य यदा शक्ति रेव वा इति अग्रिम ग्रन्थे प्रायः पञ्चदश पृष्ठानन्तरं यदा अयं संबंधः शक्तिरेव वा शक्तिरेव वा अस्ति खलु अस्य भूषणसार ग्रन्थस्य यदा व्याख्यानं भवन्तः द्रक्ष्यन्ति तदा शक्ति मात्रं विभक्त्यर्थः इति लिखितमस्ति। मात्रं इत्यस्य कः अर्थः शक्तिरेव तर्हि एव कारेण कस्य व्यावृत्तिः शक्तिमत्कारकम् इत्यस्य व्यावृत्तिः एवं खलु। केचन पदार्थाः शब्देन न उक्ताः भवन्ति किन्तु अस्माभिः आशयः अवगम्यते। एकः राजा आसीत् एक राजा था। मैं मुख से नहीं कहूंगा लेकिन मैं पूछूंगा क्या हुआ आप बता देंगे। एक राजा था वो ग्रामवासियों को दंड देने के लिए दुख देने के लिए तरह तरह का उपाय आश्रित करता था। एक दिन मरणासन्न गज को ला करके ग्राम में रख दिया और कहा जिसने कहा गजह मृतः उसको सपरिवार मैं मृत्यु दंड दे दूंगा। लोग सेवा करने लगे वो मरणासन्न था। एक दो महीना सेवा किए गज जो है एक दिन दिवंगत हो गया। अब सब लोग रोने लगे कि जिसने जाकर के नृप को सूचित किया कि गजह मृतः सा सपरिवार परिवारेन सहितः मृत्यु दंडम प्राप्स्यति। सब रो रहा था। एक संस्कृतज्ञ जो है वैयाकरण कहा क्यों रो रहे हो। कहा रे ऐसी ऐसी घटना हो गई वो राजा दंड देने के लिए गज को लाया कहा मैं जा रहा वो गया। राजा ने क्या शर्त रखा था कि जिसने कहा अपने मुख से कहेगा राजा मर गया उसको मृत्यु दंड देंगे। क्या शर्त रखा था मुख से जो बोलेगा राजा गज हाथी मर गया उसको मृत्यु दंड मिलेगा ऐसा करके स्टाम लगा दिया। वो वैयाकरण गया कहा महाराज दो दिन से ना हाथी हिल रहा है न डुल रहा है न ताक रहा है न झांक रहा है न खा रहा है न पी रहा है न उलट रहा है न पलट रहा है उसके शरीर पे मक्खियां भिन भिना रही है उसके शरीर से बदबू आ रही है। ये सब सुनने के बाद में आपका आपके मन में जो अर्थ बोध हुआ वो क्या हुआ। ऐसा राजा को भी हुआ उसने कहा गजह मृतः काये भवान उक्तवान अहम तु न उक्तवान। इसलिए सारे मंत्रियों को बुला करके इन्होंने कहा गजह मृतः इनको मृत्यु दंड दे दो। राजा को सब लोगों ने मिलकर के मृत्यु दंड दिया कष्ट से निवृत्ति हुई। तरी वा शब्दस्य वस्तुतः सिद्धान्तः अयम अर्थः शाब्दिकः नास्ति किन्तु एव कारेण एकस्य पक्षस्य व्यावृत्तिः क्रियते चेत् वा शब्दस्य विकल्पार्थकत्वं न संभवति अपितु वा इत्यस्य अर्थः वस्तुतः। अतः कुत्र लिखितम् एक तो भविष्य में कभी भी कहीं भी निश्चित रूप से आप लोग अध्यापक होंगे टीका ग्रंथों में जो लिखा हुआ है निश्चित रूप से उसका चिंतन मनन और अध्ययन करना चाहिए लेकिन लिखित मात्रेण कोई प्रमाण नहीं होता। भट्टाचार्य प्रथमा विभक्ति अर्थे
नहीं कस्यचित ग्रंथ कृता विपरीत लेखनम युक्ति बलात् वस्तु सिद्धौ बाधकम्। भट्टाचार्य कहते हैं कि किसी ग्रंथकार ने विपरीत लिख दिया, यहां टीकाकार की बात छोड़िए, वो ग्रंथकार की बात कर रहे हैं। नहीं कस्यचित ग्रंथ कृता विपरीत लेखनम युक्ति बलात् वस्तु सिद्धौ बाधकम्। किसी ग्रंथकार ने कुछ विपरीत लेखन कर दिया और युक्ति से उससे अतिरिक्त अर्थ की सिद्धि हो रही है, तो वहां पर वो बाधक नहीं होता। तो टीका ग्रंथों का अध्ययन निश्चित रूप से होना चाहिए, विचार निश्चित रूप से होना चाहिए, लेकिन उन्होंने लिखा है तो यही सत्य है ऐसा नहीं, युक्ति का अनुसंधान निश्चित रूप से करना चाहिए। और हम लोगों की सबसे बड़ी युक्ति है भाष्य। यदि भाष्य तादृशं वचनम उपलभ्यते चेत कश्चन टीकाकार लिखेत नला नवा लिखेत किंतु भाष्य वचनम एव अस्माकं वैयाकरणानां कृते प्रमाणभूतमस्ति। भाष्ये तु सप्तमी पंचम्यौ कारक मध्ये इति भाष्येन शक्ति कारकम अयमेव पक्षः सिद्धान्तितः, तर्हि सिद्धान्ते वा इत्यस्य विकल्पार्थकत्वं न संभवति, वा इत्यस्य अर्थः वस्तुतः युक्तिः अपि वर्तते अथ च भाष्यमपि प्रमाणमस्ति, तस्मात् वा शब्दस्य अर्थः वस्तुतः। टीकाकृत भी कुत्र लिखितं चेत भवतां ग्रंथे अग्रेस्या व्याख्याने, सप्तमी के बाद में, सप्तमी विभक्ति विभक्त्यर्थ के निरूपण के बाद में शक्तिरेव वा इस पंक्ति की जब आप व्याख्या पढ़ेंगे, वहां पर सारे टीकाकारों ने मात्र शब्द का कोई एव कार का शक्तिरेव यथा यथम विभक्त्यर्थः, शक्ति मात्रम यथा यथम विभक्त्यर्थः, मात्र शब्द एव कार का प्रयोग कर रहे हैं, उससे किसकी व्यावृत्ति हो रही है, उस पक्ष में वा शब्द का अर्थ विकल्प नहीं होगा। आप अपने टीका ग्रंथों में देख लीजिए, नहीं है देख करके कल आकर के मुझे बताइएगा। अपराय का जिज्ञासा अस्ति, हाँ, कर्तुरीप्सिततमं कर्म इति सूत्रे तप्रत्ययस्य वर्तमानत्वम् अर्थः अस्ति, हाँ, परंतु शब्दबोधे तस्य भानं न भवति, एवमेव ह्रस्वकरणमतन्त्रम् इत्यत्रापि दृष्टमस्ति, अधुना शब्दबोधे तस्य भानं भवेत् तथा कारणम् उपस्थितमस्ति, हाँ, परन्तु कार्यं न उत्पद्यते तथा चेत् शब्दबोधे कश्चित् संकोचः करणीयः न वा इति जिज्ञासा अस्ति। इदानीं वर्तमानत्वम् अविवक्षितम्, अविवक्षितम् इत्यस्य कः अर्थः, कर्मपदशक्यतावच्छेदकतया वर्तमानत्वम् न भासते, किंतु सूत्रजन्य शाब्द ईप्सित पदजन्य उपस्थितौ वर्तमानत्वं भासते। यदा ईप्सित पदार्थस्य निर्वचनं क्रियते तदानीं वर्तमानत्वं भासते। इतोपि अहम् एकम् उदाहरणं वदामि, यदा पचधातोः नानार्थतापत्ति आगता आसीत् खलु, तस्याः आपत्तेः वारणाय तदादिन्यायस्य अनुसरणं कृतं खलु, तत्र तदादिन्यायेन बुद्धिस्थत्वोपलक्षितत्तद्धर्मावच्छिन्ने पचधातोः शक्तिः अङ्गीकृता, एवं खलु। अत्र बुद्धिस्थत्वं किमस्ति, उपलक्षणम्। उपलक्षणम् इत्युक्ते तत् न अविद्यमानत्वे सति इतर व्यावर्तकत्वरूपम् उपलक्षणत्वम् अत्र न संभवति, अविद्यमानत्वे सति इतर व्यावर्तकत्वरूपम् उपलक्षणत्वम् न संभवति। तत्पदनिष्ठ शक्तिविषयत्वे सति तत्पदजन्य शाब्दबोधाविषयत्वम्। इदानीं घटः वर्तते तं पश्य, तर्हि बुद्धिस्तच्छब्देन बुद्धिस्थं घटं पश्य इति बोधः न भवति, किन्तु तच्छब्दस्य बुद्धिस्थत्वोपलक्षित धर्मावच्छिन्ने शक्तिः स्वीकृता वर्तते। तर्हि शक्तिग्रहकाले बुद्धिस्थत्वं तु उपलक्षणविधया भासते, किन्तु शाब्दबोधे बुद्धिस्थत्वं उपलक्षणविधयापि न भासते। भासते वा न भासते? अतः तद्वदेव पचधातोः कुत्र शक्तिः,
बुद्धिस्तत्वोपलक्षित तत्तद्धर्मावच्छिन्ने शक्तिः यदा पचत धातुना फुत्कारः विवक्षितः। उत्तम महोदयः यदा फुत्कारं करोति तदा उत्तम महोदयः पचति, अयं प्रयोगः इष्यते न वा? इष्यते। तर्हि इदानीं बुद्धिस्तत्वोपलक्षित फुत्कारत्वावच्छिन्ने पचधातोः शक्तिः अस्ति। तर्हि उत्तम महोदय यदा उत्तम महोदयः फुत्कारं करोति तदा उत्तम महोदयः पचति, अयं प्रयोगः इष्यते। अस्मात् वाक्यात् बोधः कः भवति? उत्तम महोदय कर्त्रिकः फुत्कारः, अयमेव बोधः। बुद्धिस्तत्वोपलक्षित फुत्कारत्वावच्छिन्नः, एवं बोधः भवति न भवति? तदवत् यदा ईप्सित पदस्य शक्तिग्रहः क्रियते तदानीं वर्तमानत्वं विवक्षितमस्ति। किन्तु यदा कर्मपदस्य शक्तिग्रहः क्रियते तदानीं तु वर्तमानत्वं न विवक्षितं वर्तते इति सारांशः वर्तते। अत्र कोटयः सन्ति, किन्तु प्रसंगांतरं भवति, तस्मात् ताः कोटयः अत्र न उपस्थाप्यन्ते। अवगतं वर्तमानत्वम् अविवक्षितम् इत्यस्य कः अर्थः? भवताम् एव ह्यः द्वितीयः प्रश्नः आसीत्, धार्मिकः नरकं गच्छति इत्यत्र तथा युक्तं चानिप्सितम् इत्यनेन कर्मसंज्ञा कुतो न भवति? तर्हि अहं वदामि, इच्छायाः द्वैविध्यं वर्तते, एका उत्कटेच्छा, एका सामान्य इच्छा, एवं खलु? अन्यत्र यत्र उत्कटेच्छा भवति कामनी जिज्ञासा स्थले, सा इच्छा सामान्य इच्छा नास्ति, उत्कटेच्छा वर्तते। कस्यचित् अध्ययनस्य अभ्यासः अस्ति, व्याकरणाध्ययनस्य अभ्यासः वर्तते, यदि स पञ्चदिवसपर्यन्तं स्वाध्यायं न कुरुते तदा तस्य उत्कटेच्छा भवति। इच्छा तु सर्वेषां वर्तते, यतोहि अहं पठिष्यामि चेत् मम कैरियर अग्रे सम्यक् भविष्यति, इच्छा सर्वेषाम् अस्ति। किन्तु उत्कटेच्छा अभ्यासवतां पुरुषाणामेव भवति, तस्मात् इच्छायाः द्वैविध्यं वर्तते खलु, उत्कटेच्छा एवं च इच्छा। आप लोगों में से कोई पिकनिक पे गया है कभी? उसमें से एक दो जो ऐसे होंगे बड़ा उत्साही होंगे, जो सब मैनेजमेंट वगैरह करते हैं और सबको फोन वगैरह करके, अरे भाई जो है कल चलना है, तुम तैयार हो, बस वाले से बात वगैरह करके, उनकी उत्कट इच्छा होती। और जो उसमें डिस्ट्रीब्यूट करते हैं, थोड़ा बहुत अपना सहयोग देते हैं कुछ कुछ, उनकी भी इच्छा है, इच्छा नहीं है नहीं, लेकिन उनकी सामान्य इच्छा है, और जो नेता होता है उसकी उत्कट इच्छा। तो बात समझ में आ गई ना? तो इच्छा जो है, इच्छायाः द्वैविध्यं वर्तते। इदानीं कर्तुरीप्सिततमं कर्म इति सूत्रे यदा तमता इच्छा गतातिशयितत्वं द्योत्यते तदा यदा कर्तुः उत्कटेच्छा स्यात् तादृश इच्छा विषयी भूतस्यैव कर्मसंज्ञा। सामान्यतया इच्छा विषयी भूतस्य न, उत्कटेच्छा विषयी भूतस्यैव कर्मसंज्ञा, एवं खलु? तथा युक्तं चानिप्सितं अनिप्सितम् इति वर्तते, तत्र इच्छा सामान्या भावः बोध्यते। उत्कटेच्छायाः अपि अभावः, इच्छायाः अपि अभावः। तर्हि इच्छा सामान्या भावः, द्वेष्ये उदासीने च वर्तते। अतः अनिप्सितं द्विविधं, द्वेष्यं उदासीनञ्च, एवं खलु? इदानीं उत्कटेच्छा याः विषयीभूतः कश्चन पदार्थः न वर्तते, इच्छा सामान्य विषयीभूतः पदार्थः वर्तते, तदा इदानीं तस्य कर्मसंज्ञा न स्यात्। अतः धार्मिकः नरकं गच्छति अयम् अत्रैव कर्मसंज्ञा न स्यात् इति तु मम न आग्रहः। कस्यचित् अस्ति उत्कटेच्छा न वर्तते, इच्छा सा मया किमपि करणीयं, तस्मात् अत्र अहं पठामि अतः अहं करोमि इति इच्छा सामान्यं वर्तते।
किंतु कस्यचित् उत्कट इच्छा भवति खलु, तर्हि इच्छा सामान्य विषयीभूतस्य पदार्थस्य कर्मसंज्ञा न स्यात् यदा इच्छागतातिशयितत्वं तमपा द्योत्येत, तदानीं कारागारं गच्छति अयं प्रयोगः अपि न स्यात् इति इष्यते एव। यतो हि कारागारगमनस्य सामान्य इच्छा वर्तते, तत्र अहं सुरक्षितः भविष्यामि, किन्तु उत्कट इच्छा न भवति खलु, तत्र स्वातन्त्र्यं न वर्तते, पुत्रादिभिः साकं मेलनं न भवति, ये बान्धवाः वर्तन्ते तैः साकं सम्पर्कः न भवति इति उत्कट इच्छा न भवति खलु, तदानीं कारागारं गच्छति इत्यत्र कारागारस्यापि कर्मसंज्ञा न स्यात् यदि इच्छागतातिशयितत्वं तमपा द्योत्येत। अवगतम्? अतः एतादृशम् उदाहरणं स्वयमेव ऊहनीयम्। अग्रे तत्पदनिष्ठ शक्ति विषयत्वे सति तत्पदजन्य शाब्द बोधा विषयत्वम्। कर्ता एव आश्रय, व्यापाराश्रयस्तु प्रकृत्या एव लब्धः खलु। इदानीं षष्ठी विभक्तेः प्रकृतिः का वर्तते? कर्तृशब्दः। स च कर्तृशब्दः स्वतन्त्रपरः, न तु कर्तृसंज्ञकः संज्ञकपरः। शत्रूनगमयत् स्वर्गम् इत्यादौ कर्मसंज्ञा न स्यात्, सार्थाद् हीयते इत्यादि प्रयोगानाम् अनुपपत्ति स्यात् इति शेखरग्रन्थे भवद्भिः पठितं स्यात्। अतः कर्तृशब्दः व्यापाराश्रयपरः, स्वतन्त्रपरः, स्वातन्त्र्यञ्च प्रकृतधातुपात् प्रधानीभूत व्यापाराश्रय। एवञ्च इदानीं नस् विभक्तेः अर्थः आश्रयः, सामान्यविशेषयोरभेदान्वयः इति कृत्वा व्यापाराश्रयाभिन्नः आश्रयः इति कर्तुः इत्यस्य अर्थः। अयम् एकः पन्थाः वर्तते कर्तुः इत्यस्य अर्थविवरणाय। अपरेपि पन्थानः सन्ति, यदा कारकप्रकरणस्य कदाचित् अध्ययनं स्यात् तदा अहं वक्ष्यामि, किन्तु अयमपि एकः मार्गः वर्तते। इदानीम् इप्सितानिप्सितयोः शाब्दबोधे प्रवेशः, शाब्दबोधे भानाभावात् संज्ञायामेव तस्य उपयोगः। एवम् अतः कर्म द्वितीया विभक्तेः इच्छादि रूपे अर्थे शक्तिः नोपीयते। एतावत् पर्यन्तं ह्यः आगतम् आसीत्, तथा किमर्थं वदति? तर्हि उच्यते कर्मसंज्ञा विधायकानि अनेकानि सूत्राणि वर्तन्ते, केनचित् सूत्रेण इच्छीयोद्देश्यस्य कर्मसंज्ञा विधीयते, केनचित् सूत्रेण यथा कर्तुरीप्सिततम् कर्म, अनेन कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा निरूपित विषयताश्रयस्य कर्मसंज्ञा विधीयते खलु, तथा युक्तम् चानिप्सितम् अनेन क्रियाजन्य फलाश्रयस्य इच्छीय विषयत्वाभाववतः उदासीनस्य द्वेष्यस्य च कर्मसंज्ञा विधीयते। एवं खलु? अभिसिंहस्थासां कर्म अधिपूर्वाणां येषाम् आधारः कर्मसंज्ञकस्य, हरिः वैकुण्ठम् अधिशेते। तर्हि अत्र आधारस्य कर्मसंज्ञा अधिसिंहस्थासां कर्म इति सूत्रेण विधीयते। तद्वदेव गतिबुद्धि प्रत्यवशानार्थ शब्द कर्मा कर्मकाणां अणिकर्ता सणौ, अनेन सूत्रेण गत्यर्थक धातूनां प्रयोगे अर्यन्तावस्थायाः यः कर्ता तस्य अर्यन्तावस्थायां कर्मसंज्ञा विधीयते। एवं खलु? यदि कर्म पदार्थे इच्छादीनां प्रवेशः स्यात्, तर्हि इदानीं पश्यन्तु उदाहरणार्थं कर्तुरीप्सिततमं कर्म इति सूत्रेण बोधितम् एकं कर्म, तथा युक्तं चानिप्सितम् इति सूत्रेण बोधितम्
अपरं कर्म अभिसिंहस्थासां कर्म इति सूत्रेण बोधितं अपरं कर्म गतिबुद्धि प्रत्यवशानार्थ शब्द कर्मा कर्मकाणां अणिकर्ता सणौ इति सूत्रेण बोधितं अपरं कर्म अकथितं च इति सूत्रेण बोधितं अपरं कर्म एवं खलु। तर्हि यदि अत्र कर्तुरीप्सिततमं कर्म इति सूत्रेण या कर्म संज्ञा विहिता तत्र कर्मपद वाच्यकोटौ इच्छादीनां प्रवेशः भवति चेत् अत्र तथा युक्तं चानिप्सितम् इति सूत्रेण विहिते कर्मणि अस्य लक्षणस्य अव्याप्तिः। यतो हि अत्र कर्मलक्षणं किम्? इच्छा घटितं कर्मलक्षणम्। अत्र अनिच्छा घटितं कर्मलक्षणम्। तर्हि इच्छा घटित कर्मलक्षणस्य अनिच्छा घटित कर्मलक्षणे अव्याप्तिः। अनिच्छा घटित कर्मलक्षणस्य यत्र आधार घटित कर्मलक्षणं वर्तते अधिसिंहस्थासं कर्म तत्र अव्याप्तिः। एवमेव अर्यन्तावस्थायाः कर्तुः ण्यन्तावस्थायां यत्र कर्मसंज्ञा भवति तत्र एतत् लक्षणत्रयस्यापि अव्याप्तिः। किन्तु कर्मणि द्वितीया इति सूत्रघटक कर्म शब्देन तु यावन्ति कर्मसंज्ञा विधायकानि सूत्राणि वर्तन्ते तैः सूत्रैः विहितं कर्म कर्मणि द्वितीया इति सूत्रघटक कर्मपदेन ग्राह्यं वर्तते। अतः कर्मणि द्वितीया इति सूत्रघटक कर्मपदेन सर्वेषां कर्मणां ग्रहणं यथा स्यात् तदर्थं सर्वकर्मानुगतं किञ्चित् एकं लक्षणं वक्तव्यं तच्च क्रियाजन्यफलाश्रयत्वं कर्मत्वं अदः एव लक्षणं भवितुम् अर्हति। अत्र इच्छायाः इच्छाभावस्य आधारस्य अर्यन्तावस्थायाः अकथितञ्च अपादानादिविशेषैः अभिवक्षितं कर्मत्वेन च विवक्षितं कारकं कर्मसंज्ञकं स्यात् इत्यादि विवक्षा विवक्षयोः प्रवेशः न वर्तते तस्मात् सर्वानुगतम् इदमेव कर्मलक्षणं भवति। किञ्च यथा आधारादेः इदानीं देवदत्तः यज्ञदत्तं ग्रामं गमयति अत्र यज्ञदत्तस्य गतिबुद्धि प्रत्यवशानार्थ शब्द कर्मा कर्मकाणाम् इति सूत्रेण कर्मसंज्ञा भवति खलु। तत्र देवदत्तः यज्ञदत्तं ग्रामं गमयति अत्र यज्ञदत्तं इत्यस्मात् द्वितीयान्तात् शब्दात् अर्यन्तावस्था विशिष्ट अर्यन्तावस्थायाः यः कर्ता देवदत्तः तत्कर्मक अयं बोधः भवति अर्यन्तावस्था कर्तृकर्मक एतादृशः बोधः भवति वा। देवदत्तः यज्ञदत्तं ग्रामं गमयति अस्मात् वाक्यात् कीदृशः बोधः भवति देवदत्तकर्तृक यज्ञदत्तकर्मक ग्रामकर्मक उत्तरदेशसंयोगानुकूलव्यापारानुकूलव्यापारः अयमेव बोधः अस्ति खलु। किन्तु देवदत्तकर्म वर्तते ग्रामकर्म वर्तते ग्राम पदार्थस्य कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा। इदानीं यज्ञदत्तस्य गतिबुद्धि प्रत्यवशानार्थ शब्द कर्मा कर्मकाणाम् इति सूत्रेण कर्मसंज्ञा। तर्हि यज्ञदत्तस्य या कर्मसंज्ञा वर्तते सा कर्मसंज्ञा कीदृशी वर्तते अर्यन्तावस्थायाः कर्तुः देव यज्ञदत्तस्य कर्मसंज्ञा अस्ति। तर्हि गतिबुद्धि इति सूत्रेण विहितः बोधितः कर्मपदार्थः अर्यन्तावस्थायाः यः कर्ता स एव अर्यन्तावस्थायां कर्मसंज्ञकः भवति। किन्तु शाब्दबोधे यदि अर्यन्तावस्थायाः कर्तुः अपि शाब्दबोधे भानं स्यात् तर्हि
देवदत्ता यज्ञदत्तं ग्रामं गमयति अस्मात् वाक्यात् कीदृशः बोधः देवदत्त कर्त्रिक अर्यन्तावस्थायाः यः कर्ता यज्ञदत्तः तत्कर्मक ग्रामकर्मक उत्तर देश संयोगानुकूल व्यापारानुकूल व्यापार एतादृशः बोधः स्यात् एतादृशः बोधः भवति न भवति एवमेव अकथितञ्च गान्धोक्तिपयः अस्मात् वाक्यात् कीदृशः बोधः गोकर्मक पयकर्मक दोहनानुकूल व्यापारः अथवा क्षरणानुकूलो व्यापारः अयमेव बोधः भवति खलु न तु अब अपादानादि विशेष संज्ञाभिः अभिवक्षितम् कर्मत्वेन च विवक्षितम् गोकर्मकम् पयकर्मकम् दोहनम् इति बोधः भवति न भवति सामान्यतया शाब्दबोधे कर्मणा एव बोधः भानं भवति तदवत् अत्रापि इप्सितानिप्सितयोः कर्मसंज्ञायामेव उपयोगः कर्मपदार्थवाच्यकोटौ इप्सितानिप्सितयोः प्रवेशः न वर्तते तस्मात् क्रियाजन्यफलाश्रय एव कर्मपदार्थः अस्ति इदानीं भवतां प्रश्नस्य एतावता प्रबन्धेन क्रियाजन्यफलाश्रयः कर्म इति निश्चितं खलु तर्हि इदानीं तथा युक्तं चानिप्सितं कर्तुरीप्सिततमं कर्म इति सूत्रयोः स्थाने क्रियाजन्यफलाश्रयः कर्म एतावदेव सूत्रमस्तु पृथक्तया सूत्रं किमर्थं क्रियते क्रियाजन्य इदानीं पश्यन्तु ग्रामं गच्छति इत्यत्र ग्रामे क्रियाजन्यफलाश्रयत्वं वर्तते न वा ग्रामस्य कर्मसंज्ञा केन सूत्रेण भवति स्म तर्हि कर्तुरीप्सिततमं कर्म इति सूत्रेण यावतां पदार्थानां कर्मसंज्ञा भवति स्म ते सर्वेपि पदार्थाः क्रियाजन्यफलाश्रया एव वर्तन्ते अतः क्रियाजन्यफलाश्रयत्वेन कर्तुरीप्सिततमं कर्म इति सूत्रस्य यानि लक्ष्यानि वर्तन्ते तानि सर्वाणि संगृहीतानि भवन्ति तथा युक्तं चानिप्सितम् इत्यनेन सूत्रेण तृणस्य अथ च द्वेष्यस्य चौरस्य कर्मसंज्ञा अथवा विषस्य कर्मसंज्ञा तृणं ग्रामं गच्छन् तृणं स्पृशति विषं भुङ्क्ते लघु शब्देन्दुशेखरे चौरान् पश्यति एवं खलु तर्हि इदानीं तथा युक्तं चानिप्सितम् इति सूत्रस्य त्रीणि लक्ष्यानि प्राप्तानि तृणम् इति एकं विषम् इति द्वितीयम् एवं चौरान् पश्यति एषु त्रिषु लक्ष्येषु क्रियाजन्यफलाश्रयत्वम् अस्ति न वा अतः क्रियाजन्यफलाश्रयत्वेन उभयोः सूत्रयोः यानि लक्ष्यानि वर्तन्ते तानि सर्वाण्यपि संगृहीतानि भवन्ति इप्सितानिप्सितयोः शाब्दबोधे तु भानं न भवति इति भवद्भिः सिद्धान्तिभिः स्वयमेव अङ्गीकृतं वर्तते तर्हि उभयोः सूत्रयोः स्थाने क्रियाजन्यफलाश्रयं कर्म इति एकविधमेव सूत्रम् अस्तु लाघवा तर्हि तथा किमर्थोन्नोच्यते तर्हि उच्यते यदि एकविधं सूत्रं कदा वक्तुं शक्यते उभाभ्यां सूत्राभ्यां यानि लक्ष्यानि सिद्ध्यन्ति स्म तानि सर्वाण्यपि लक्ष्यानि यदि क्रियाजन्यफलाश्रयः कर्म इति एकेन योगेन सिद्धाः भवेयुः तदा एव लघुयोगेन उभयोः योगयोः वैयर्थ्यम् आपादयितुं शक्यते किन्तु तथा न वर्तते कुतः कर्तुरीप्सिततमं कर्म इदं सूत्रं यदा भवति तदा अग्नेर्माणवकं वारयति
इत्यत्र मानवकस्य कर्म संज्ञा भवति। कर्तुरीप्सिततमं कर्म इति सूत्रं यदि न स्यात् तथा सति अग्नेर मानवकं वारयति अस्मिन् प्रयोगे मानवकस्यापि वारणार्थानां ईप्सिता इति सूत्रेण अपादान संज्ञा प्रसज्येत। कुतः इति चेत् यदा कर्तुरीप्सिततमं कर्म इति सूत्रे तमत् ग्रहणं नास्ति अथवा संपूर्णं सूत्रं न वर्तते तदा वारणार्थानां ईप्सितः अदः सूत्रं क्रियाजन्य फलाश्रयः कर्म इति सूत्रस्य अपवादः भवति। कथं? यत्किञ्चित् धातुपस्थाप्य क्रियाजन्य फलाश्रयस्य कर्मसंज्ञा कटं करोति ग्रामं गच्छति इत्यादौ क्रियाजन्य फलाश्रयः कर्म इति नूतन योगेन कर्मसंज्ञा विहिता। इदानीं बारी धातु विशेष धातु वर्तते एवञ्च बारी धातुपस्थाप्य क्रियाजन्य फलाश्रयत्वेन कर्म संज्ञा प्राप्ता वर्तते अग्नेः मानवकस्य च। यदि अत्रापि क्रियाजन्य फलाश्रयं कर्म इति नूतन योगेन कर्म संज्ञा स्यात् तर्हि वारणार्थानां इप्सितः इति सूत्रं सर्वथा निरवकाशं स्यात्। अतः निरवकाशो विधिः अपवादाय कल्प्यते। तस्मात् इदानीं निरवकाशं भूत्वा क्रियाजन्य फलाश्रयः कर्म इति सूत्रं प्रबाध्य अपवादत्वात् मानवकस्यापि बारिधातु प्रयोगे कर्मसंज्ञां बाधित्वा अपादान संज्ञा एव स्यात् तथा च अग्नेर मानवकात् वारयति इति अनिष्टं रूपं सिद्धेत् इष्टं रूपं न सिद्ध्यति। यदा कर्तुरीप्सिततमं कर्म इति सूत्रं क्रियते तदा तु वारणार्थानां ईप्सितः इति सूत्रं कर्तुरीप्सिततमं कर्म इति सूत्रस्य अपवादः न भवति। कुतः? सामान्यतया ईप्सिततमस्य कर्मसंज्ञा भवति ईप्सितस्य वारिधातु प्रयोगे ईप्सितस्य अपादानसंज्ञा भवति। विषयभेदः जातः न वा? विषयभेदः जातः। अतः वारणार्थानां ईप्सितः इति सूत्रं ईप्सितस्य अग्नेः अपादान संज्ञां कृत्वा सावकाशः वर्तते। यः ईप्सिततमः वर्तते मानवकः सः ईप्सितः अपि अस्ति। अतः यद्यपि ईप्सितत्वात् मानवकस्यापि वारणार्थानां ईप्सितः इति सूत्रेण अपादान संज्ञा प्राप्ता कर्तुरीप्सिततमं कर्म इति सूत्रेण ईप्सिततमत्वात् मानवकस्य कर्मसंज्ञा प्राप्ता तर्हि एककालावच्छेदेन उभयोः संज्ञयोः प्राप्तिः वर्तते तथा च विप्रतिषेधः जातः। अन्यत्रान्यत्र लब्धावकाशयोः युगपद एकस्मिन् लक्ष्ये प्राप्तिः तुल्यबल विरोधः स एव विप्रतिषेधः। अत्र वारणार्थानां ईप्सितः इति सूत्रम् अग्नेर्मानवकं वारयति इत्यत्र अग्नेः अपादान संज्ञां कृत्वा सावकाशः वर्तते। घटं करोति इत्यादौ कर्तुरीप्सिततमं कर्म इदं सूत्रं घटस्य कर्मक संज्ञां कृत्वा सावकाशः वर्तते। इदानीं ईप्सिततमस्य मानवकस्य कर्मसंज्ञा अथ च वारणार्थानां ईप्सितः इति सूत्रेण अपादान संज्ञा च प्राप्ता वर्तते युगपद् तर्हि विप्रतिषेधः जातः। विप्रतिषेधे परं कार्यं तस्मात् परत्वात् अत्र कर्मसंज्ञा एव भवति अपादान संज्ञा न भवति। अवगतम्? अतः अग्नेः अपादान संज्ञां बाधयितुं
कर्तुरीप्सिततमं कर्म इति सूत्रं आवश्यकम् आवश्यकं वर्तते चेत् इदानीं अनीप्सितस्य तृणस्य विषस्य चौरस्य च कर्मसंज्ञा न स्यात् तदर्थं तथा युक्तं चानीप्सितं इदं सूत्रमपि आरंभणीयम् अतः क्रियाजन्य फलाश्रयं कर्म फलाश्रयः कर्म अतः सूत्रं परित्यज्य भगवता पाणिनिना तथा युक्तं चानीप्सितं कर्तुरीप्सिततमं कर्म इति विभक्ततया सूत्रं सूत्रद्वयं भगवता पाणिनिना प्रणीतं वर्तते विषयः अवगतः विषयः अवगतः न वा अवगतः कोई दिक्कत हाँ पृच्छत इदानीं कर यंत्रे तथा युक्तम चानीप्सितम इति सूत्रम किमर्थम भवता इदानीं कर्तुरीप्सिततमं कर्म इति सूत्रम आवश्यकम् अस्ति न वा कुतः मानवकस्य अपादान संज्ञां बाधितुम् अस्ति खलु तर्हि इदानीं तथा कर्तुरीप्सिततमं कर्म इति सूत्रम आरंभणीयम् इदं सूत्रम यदि आरभ्यते तदा वेश्यस्य उदासीनस्य च कर्मसंज्ञा विधानार्थं भवतां पार्श्वे द्वौ मार्गौ अस्तः एकः मार्गः वर्तते क्रियाजन्य फलाश्रयः कर्म इति नूतन योगः स्वीक्रियतां अथवा तथा युक्तं चानिप्सितं इति भगवता यत् पाणिनिना यत् सूत्रं प्रणीतं वर्तते तत् सूत्रं स्वीक्रियतां एवं खलु यतो हि ग्रामं गच्छन् तृणं स्पृशति इत्यत्र तृणस्य कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा भवितुं नार्हति विषं भुङ्क्ते इत्यत्र विषस्य कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेण भवितुं नार्हति चौरान् पश्यति इत्यत्र चौरस्य कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा भवितुं नार्हति एवं खलु अतः अनीप्सितस्य द्वेष्यस्य उदासीनस्य च कर्मसंज्ञा विधातव्या वर्तते तदर्थं क्रियाजन्य फलाश्रयः कर्म इति नूतन योगः क्रियते चेत् अयं योगः गुरुभूतः भवति एवं खलु तस्मात् लघुभूतं लघुशरीरकं योगं तथा युक्तं चानिप्सितं इति योगं एव स्वीकरोतु तर्हि तथा युक्तं चानिप्सितम् इति योगः किमर्थम् अङ्गीकरणीयः अनीप्सितस्य अनीप्सितस्य अथ कर्मसंज्ञा स्यात् अनीप्सितस्य द्वेष्यस्य उदासीनस्य च कर्मसंज्ञा विधानार्थं कर्तुरीप्सिततमं कर्म इति योगः किमर्थम् अङ्गीकरणीयः ईप्सिततमः अग्नेः माणवकं माणवकं वारयति तत्र माणवकस्य एवं वक्तव्यं वारि धातु प्रयोगे माणवकस्य अपादान संज्ञां बाधितुं परत्वात् अपादान संज्ञां बाधितुं कर्तुरीप्सिततमं कर्म इति सूत्रं अंगीकरणीयम् आगतम् इदानीं उत्तम महोदय इदानीं महाराज जी परिष्कार रिचित से भी कुछ बताए कि ठीक इति एकः मार्गः परिष्कार रीत्यापि इदानीं ईप्सिततमत्वं मानवके एव वर्तते अग्नौ नास्ति एवं खलु इति वक्तव्यं यतो हि अन्यत्रान्यत्र लब्धावकाशयोः यदि विप्रतिषेधः दर्शनीयश्चेत् कर्तुरीप्सिततमं कर्म इति सूत्रस्य अप्राप्तियोग्यस्थले वारणार्थानां ईप्सिता इति सूत्रस्य यदि चारितार्थ्यमस्ति तदा एव तस्य सावकाशता वक्तुं शक्यते यदि अग्नेः अपि अपादानसंज्ञा प्राप्ता
अथ च कर्म संज्ञा प्राप्ता तदा अपादान संज्ञा सावकाशा अस्ति इति वक्तुं न शक्यते। शक्यते एवमेव वारणार्थानां इप्सिता इति सूत्रस्य अप्राप्ति योग्य स्थले कर्तुरीप्सिततमं कर्म इति सूत्रं यदि चरितार्थं तदा तस्य सावकाशता वक्तुं शक्यते। तर्हि जिज्ञासा भवति मानवके ईप्सिततमत्वं वर्तते अग्नौ ईप्सिततमत्वं नास्ति इति इदमेव आगतं सिद्धान्ततः खलु। सिद्धान्ततः किम् आगतम् तो नास्ति अग्नौ केवलं ईप्सितत्वं वर्तते मानवके च ईप्सितत्वमपि अस्ति ईप्सिततमत्वमपि अस्ति। तर्हि इदानीम् ईप्सिततमत्वं मानवके एव अस्ति अग्नौ नास्ति इति कुतः? तर्हि किन्नाम ईप्सितत्वं वारणार्थानाम् ईप्सितः इति सूत्रघटक ईप्सितत्वं नाम किम्? अथ च कर्तुरीप्सिततमं कर्म इति सूत्रघटकम् ईप्सिततमत्वं नाम किम् इति अनयोः यदा परिष्कारः भवति तदा सम्यक्तया द्रष्टुं शक्यते। एवं खलु मोबाइल यंत्रमस्ति अत्र यदि धूलिकणाः स्यु और कुछ देखना हो साफ साफ ठीक ठाक देखना हो तो इसको परिष्कार करते हैं कि नहीं? बिना परिष्कार दर्पण में यदि मुख देखना हो और दर्पण में एक महीने के लिए आप लोग घर चले जाइए दर्पण के ऊपर धूल आ जाता है कि नहीं? तो धूल वाले दर्पण में चेहरा देखते हैं तो बहुत साफ साफ दिखता है ना। हाँ तो साफ साफ चेहरा देखने के लिए क्या करेंगे? परिष्कार करेंगे। तरी अत्रापि दृश्यते अहम बदामी अतः भवन्तः अनुमन्यन्ते यत् अग्नौ केवलम ईप्सितत्वम् अस्ति मानवके ईप्सितत्वमपि अस्ति ईप्सिततमत्वमपि अस्ति किन्तु किन्नाम ईप्सितत्वम्? ईप्सितत्वम् इत्युक्ते वारणार्थानाम् ईप्सितः इति सूत्रघटकम् ईप्सितत्वं नाम किम्? तर्हि प्रत्यासत्या वारिधातूपस्थाप्य क्रियाजन्य फलाश्रयत्वम्। वारिधातूपस्थाप्य क्रियाजन्य फलाश्रयत्वम् ईप्सितत्वम्। ईप्सिततमत्वं नाम यत् किञ्चित् धातुपात प्रधानीभूत व्यापारजन्य फलाश्रयत्वम् ईप्सिततमत्वम्। ईप्सिततमत्वं नाम यत् किञ्चित् धातुपात प्रधानीभूत व्यापारजन्य फलाश्रयत्वम्। फलाश्रयत्वम् इत्युक्ते तद्धात्वर्थ फलाश्रयत्वम् इत्याशय मञ्जूषायां तथैव कर्मलक्षणं कृतं वर्तते। इदानीं पश्यन्तु लक्ष्यं मनसि धर्तव्यम्। ईप्सिततमत्वं कुत्र नास्ति? अग्नौ न वर्तते ईप्सिततमत्वम्। एवं खलु मानवके ईप्सितत्वमपि अस्ति ईप्सिततमत्वमपि अस्ति। स्थितिः का वर्तते? मानवकः गच्छति अग्नेः स्पर्शं कर्तुम् इच्छति मानवकः माता तं वारयति। तर्हि इदानीं मानवके मानवकस्य यः उत्तरदेशसंयोगानुकूलः व्यापारः सः व्यापारः अवरुद्धः वर्तते मातुः व्यापारेण। एवं खलु बालकः एवमेवं गच्छति उत्तरदेशसंयोगानुकूलव्यापारं करोति माता अत्र आगता माता बालकं मानवकम् अप्सारयति तर्हि मानवकस्य व्यापारः मातुः व्यापारेण अवरुद्धो न वा? अवरुद्धः। एवं खलु तर्हि इदानीं वारिधातोः अर्थः उत्तरदेशसंयोगानुकूलव्यापाराभावानुकूलव्यापारः। एवं खलु उत्तरदेश व्यापारः वारिधातोः अर्थः अत्र प्रधानीभूतः व्यापारः द्वितीयः व्यापारः वर्तते। तर्हि ईप्सिततमत्वं नाम
यत्किंचित् धातुपात प्रधानीभूत व्यापारः इत्युक्ते अत्र द्वौ व्यापारौ अस्तः प्रथमः व्यापारः अभावात् प्राक् एकः व्यापारः एवञ्च द्वितीयः व्यापारः तर्हि प्रधानीभूतः व्यापारः कः द्वितीयः व्यापारः तर्हि वारि धातुपस्था यत्किञ्चित् धातुपदेन वारि धातु उच्यते वारि धातुपस्थाप्य प्रधानीभूत व्यापारः द्वितीयः व्यापारः तज्जन्य फलम् उत्तरदेश संयोगानुकूल व्यापाराभावरूपं फलम् तदाश्रयत्वम् अग्नौ अस्ति मानवके वा अस्ति मानवके अस्ति यतो हि मातुः व्यापारेण मानवकस्य व्यापाराभावः सम्पादितः तर्हि इदानीं ईप्सिततमत्वं कुत्र अस्ति मानवके वर्तते ईप्सितत्वे तु प्रधानीभूतत्वं न निविष्टम् अस्ति वारि धातुपस्थाप्य व्यापारजन्यफलाश्रयत्वं वारि धातुपस्थाप्य व्यापारजन्यफलाश्रयत्वं अत्र वारि धातुपस्थाप्य व्यापारजन्यफलाश्रयत्वं अग्नौ अपि अस्ति मानवकेऽपि वर्तते इति कृत्वा ईप्सितत्वं उभयत्रापि अस्ति वारि धातुपस्थाप्य व्यापारजन्यफलाश्रयत्वरूपम् ईप्सितत्वं मानवकेऽपि वर्तते अग्नौ अपि अस्ति ईप्सिततमत्वं कुत्र अस्ति मानवके एव एवञ्च कर्तुरीप्सिततमं कर्म इति सूत्रेण अग्नेः कर्मसंज्ञा प्राप्ता अस्ति कुतः प्राप्ता न वर्तते ईप्सित अग्नेः ईप्सिततमत्वाभावः तस्मात् कर्तुरीप्सिततमं कर्म इति सूत्रस्य अप्राप्तियोग्यस्थले अग्नौ वारणार्थानां ईप्सिता इति सूत्रस्य सावकाशता वर्तते इदानीं वारणार्थानां ईप्सितः इति सूत्रस्य अप्राप्तियोग्यस्थले घटं पश्यति घटं करोति अत्र वारि धातोः प्रयोगः नास्ति अतः वारणार्थानां ईप्सितः इति सूत्रस्य अप्राप्तियोग्यस्थले घटं करोति इत्यत्र कर्तुरीप्सिततमं कर्म इति सूत्रस्य सावकाशता वर्तते एवं खलु इदानीं मानवकस्य उभाभ्यां सूत्राभ्यां कर्मसंज्ञा अपादानसंज्ञा च प्राप्ते स्तः तर्हि परत्वात् अपादानसंज्ञां बाधित्वा कर्मसंज्ञा भवति अपादानम् उत्तराणि कारकाणि बाधन्ते अतः मानवकस्य अपादानसंज्ञा एव भवति यदि कश्चन परिष्कारपन्थाः आसीत् आचार्यः यदा परिष्कारं पाठयिष्यन्ति तत्र अयं सर्वोऽपि विचारः वर्तते तमपि ग्रहणेन स्वप्रयोज्यत्वलाभः तद्रीत्या अग्निर्माणवकं वारयति इत्यत्र कथं वारणं भवति इति विचारः वर्तते इदानीं कारकप्रकरणस्य सः विचारः इदानीं तु सुवर्थप्रकरणे अस्माभिः विचारः क्रियते अत्रत्यः प्रसङ्गः एवं योजयितुं शक्यते एवं खलु तस्मात् ईप्सितत्वम् उक्तं वारि धातुपस्थाप्य व्यापारजन्यफलाश्रयत्वं प्रत्यासत्या इत्यपि योजनीयं यतो हि मया किम् उक्तं वारणार्थानां ईप्सित इति सूत्रघटकम् ईप्सितत्वं नाम प्रत्यासत्या वारि धातुपस्थाप्य क्रियाजन्यफलाश्रयत्वं तत्र व्यापार इत्युक्ते द्वयोः अपि व्यापारयोः सङ्ग्रहः भवति भवतु अतः एव उभयत्र ईप्सितत्वम् एवम् एवम् ईप्सितलक्षणे प्रधानीभूतव्यापार इत्यस्य न ग्रहणम् ईप्सिततमलक्षणे प्रधानीभूतव्यापार इत्यस्य प्रवेशः वर्तते तर्हि एतावता द्वितीया विभक्तेः आश्रयः अर्थः शक्यः वर्तते एतावत्पर्यन्तम् अस्माभिः आगतम् इदानीं प्रश्नः आश्रये यदि द्वितीया विभक्तेः शक्तिः अङ्गीक्रियते चेत् महद्गौरवं भवति कुतः यदि आश्रयः शक्यः चेत् शक्यतावच्छेदकम् आश्रयत्वं
वक्तव्य। तच्च आश्रयत्वं फलव्यापारादि निरूपक भेदेन अनंतं भवति, यतो हि अनंतानि फलानि वर्तन्ते, अनंताः व्यापाराः वर्तन्ते। तर्हि आश्रयत्वम् आश्रयत्वम् इत्युक्ते मित्राणि आधीयत्वम् आधीयता, एवं खलु? आधीयता, अधिकरणता, प्रतियोगिता, अनियोगिता, एते सर्वेपि पदार्थाः निरूपकभेदेन भिद्यन्ते, निरूपकभेदेन भिद्यन्ते। अत्र पश्यन्तु, अत्र अधिकरणता अस्ति न वा? ज्यादा गंभीर मत लीजिए, आनंद में। अत्र अधिकरणता अस्ति न वा? देखिए टेबल के ऊपर क्या है, ग्लास। कौन आधेय है, कौन अधिकरण है? तरी अत्रापि अधिकरणता वर्तते। पुनः चषकः अधिकरणम् अस्ति न वा? कस्य? कैप जो है, कैप, मुझे भी इसका संस्कृत नहीं आता। अस्य अधिकरणं चषकः वर्तते, तरी अत्रापि अधिकरणता अस्ति न वा? किम् एतन्निष्ठाधिकरणता अथ च चषक निष्ठाधिकरणता एका एव अस्ति वा भिन्ना भिन्ना वर्तते? उतः यतो हि अस्याः अधिकरणतायाः निरूपकः आधेयः चषकः भिन्नः, चषक निष्ठाधिकरणतायाः निरूपकः आधेयः कैप सः भिन्नः इति कृत्वा निरूपक भेदेन अधिकरणता भिद्यते, एवञ्च निरूपक भेदेन आधेयता अपि भिद्यते। तर्हि इदानीं आश्रय इत्युक्ते फलाश्रयः, एवं खलु? आश्रय इत्युक्ते फलाश्रयः। तर्हि इदानीं आश्रय फलाश्रयः इत्युक्ते ग्रामः फलाश्रयः वर्तते। तर्हि फलमस्ति उत्तरदेशसंयोगः, फलाश्रयः ग्रामः, तर्हि सः ग्रामं गच्छति इत्यत्र ग्रामरूप आश्रये एव द्वितीया विभक्तेः शक्यः वर्तते। तर्हि ग्रामाभिन्न आश्रयवृत्ति आश्रयत्वम् अत्र शक्यतावच्छेदकं वक्तव्यम्, एवं खलु? इदानीम् आश्रयत्वमपि निरूपकभेदेन भिद्यते। आश्रयत्वम् इत्युक्ते आधेयत्वं, यथा निरूपकभेदेन अधिकरणता भिद्यते तदवत् निरूपक भेदेन आधेयता आश्रयता अपि भिद्यते। निरूपक अत्र फलं निरूपकं भवति, व्यापारः निरूपकः वर्तते। फलं जितने धातु हैं सारे धातु के अर्थ फल है ही, यदि 2018 धातु हैं तो फल कितने होंगे, तो निरूपक भी कितने होंगे, तो आश्रयत्व भी कितना मानना पड़ेगा, 2018। निरूपक भेदेन आश्रयत्वं भिद्यते खलु, तर्हि अत्र निरूपकं वर्तते फलं, फलं यदि अनेकं वर्तते चेत् आश्रयत्वमपि, यदि आश्रयत्वम् अनेकमस्ति चेत् आश्रयः अपि, धर्मस्य अनेकत्वे धर्मिणः अनेकत्वम्, धर्मः यदि अनेकविधः चेत् धर्मी एकः भवितुं नार्हति, धर्मी अपि भिन्नः भिन्नः। अत्र घटत्वं पटत्वं च भिन्नं भिन्नं वर्तते न वा? अतः घटपटयोर्भेदः, घटपटयोर्भेदः अस्ति। तर्हि अत्र शक्यतावच्छेदकानन्त्यापत्तिः, शक्यतावच्छेदकस्य आश्रयत्वस्य आनन्त्ये शक्तेः आनन्त्यापत्तिः, शक्तिभेदनियामकः शक्यतावच्छेदकभेदः। घटपदीया घटनिष्ठाशक्ति, पटपदीया पटनिष्ठाशक्ति भिन्ना वर्तते, कुतः? यतो हि शक्यतावच्छेदकं घटत्वं पटत्वञ्च भिन्नं भिन्नं वर्तते, अतः शक्यतावच्छेदकभेदात् शक्तिः भिद्यते।
अत्र शक्यतावच्छेदकं किमस्ति आश्रयत्वं तच्च आश्रयत्वं निरूपक भेदेन भिन्नं भिन्नं वर्तते अनेक विधम अस्ति यत् शक्तिपि शक्तिरपि अनेक विधास्य तर्हि आश्रये यदि शक्तिः अंगीक्रियते चेत् अनेकविध शक्यतावच्छेदकत्वं भवद्भिः कल्पनीयम् एवञ्च शक्तेः आनन्त्यमपि कल्पनीयम् इति प्रश्नः तस्य समाधानं कौण्डभट्टः ददाति यत् आश्रयत्वं अखण्डोपाधिरूपं शक्यतावच्छेदकम् आश्रयत्वं अखण्डोपाधिरूपं शक्यतावच्छेदकम् एवं खलु आश्रयत्वं अखण्डोपाधिरूपम् आश्रयत्वमत्र अखण्डोपाधिः वर्तते उपाधिः द्विविधः सखण्डोपाधिः अखण्डोपाधिः उपाधिः द्विविधः भवति सखण्डोपाधिः अखण्डोपाधिः अखण्डोपाधेः लक्षणं किं वर्तते ज्ञायते अखण्डोपाधेः लक्षणमस्ति निरूपक भेद निरूपक भेदेन भेदरहितत्वं निरूपक भेदेन भेदरहितत्वं अखण्डोपाधित्वं अथवा निरवच्छिन्न शक्तित्वं अखण्डोपाधित्वं तस्य निर्वचनम् अहम् अग्रे करोमि आश्रयत्वं अखण्डोपाधिः वर्तते इदानीं निरूपक भेदेन भेदः आगतः खलु आगतः आसीत् तर्हि अखण्डोपाधि इत्यस्य अर्थः निरूपक भेदेन भेदरहितत्वं अथवा निरूपक भेद कृत भेद शून्यत्वं निरूपक भेद कृत भेद शून्यत्वं अखण्डोपाधित्वं तर्हि अत्र आश्रयत्वं अखण्डोपाधिः वर्तते निरूपक भेदेपि आश्रयत्वे भेदः न भवति अथवा न भवति कुतः इति चेत् उच्यते यथा गोत्वं जातिः वर्तते खलु जातिः वर्तते गोत्वं जातिः अस्ति येषां नये जातौ व्यक्तौ च पदानां शक्तिः वर्तते जातौ अपि शक्तिः अस्ति व्यक्तौ अपि शक्तिः वर्तते अयं खण्डशक्तिः इति उच्यते न केवलं जातौ शक्तिः न केवलं व्यक्तौ शक्तिः अपि तु जातौ व्यक्तौ च शक्तिः खण्डशक्तिः उच्यते भूतिग्रन्थे अयं खण्डशक्तिवादः भाष्यकाराणाम् अभिप्रेतः वर्तते इति भाष्यतत्त्वविदस्तु इत्यनेन खण्डशक्तिवादः भाष्यकाराणाम् अभिप्रेतः वर्तते यतोहि पस्पसाहनिके द्रव्यं पदार्थः आकृतिर्वा पदार्थः आकृति वा पदार्थः इति विकल्प्य उभयथापि आचार्येण सूत्राणि प्रणीतानि अर्थात
आकृति इत्युक्ते जाति ही अपि पदार्थः वर्तते तत्र च भाष्यकारैः जात्याख्यायां एकस्मिन् बहुवचनमन्यतरस्याम् इति भगवतः पाणिनेः सूत्रं प्रमाणत्वेन उपस्थापितं कैयटेन च सकृजगतो विप्रतिषेधे यद् बाधितं तद् बाधितमेव इयं परिभाषापि पदानां जाति ही वाच्या वर्तते इत्यत्र प्रमाणं भवति पदानां व्यक्ति ही वाच्या अस्ति तत्र तत्रापि सूत्रकारस्य सूत्रमेव प्रमाणं स्वरूपाणां एकशेष एक विभक्तौ अतः भाष्यकाराणां नये पदानां जातौ शक्ति ही अथ च व्यक्तौ शक्ति ही इति खंड शक्तिवाद एवञ्च जात्याख्यायां एकस्मिन् बहुवचनमन्यतरस्याम् इदं सूत्रं भाष्ये प्रत्याख्यातम् यतो हि यदा खंड शक्ति ही वर्तते तरी जाति मात्रस्य पदेन उपस्थितिश्चिकीर्षिता तदा जातेः बोधः भविष्यत्येव तत्र जातेः एकत्वात् एकवचनमेव प्राप्तं बहुवचनस्य प्राप्तिरेव नास्ति तदर्थं जात्याख्यायां एकस्मिन् बहुवचनमन्यतरस्याम् इति सूत्रं नारम्भणीयम् यदि व्यक्तेः बोधः अपेक्षते तर्हि खण्डशक्तिवादे जातेः व्यक्तेश्च स्वातन्त्र्येण उपस्थितिः भवितुम् अर्हति खलु यथा धातोः फले व्यापारे च खण्डशक्तिः वर्तते अतः फलस्य स्वातन्त्र्येण उपस्थितिः व्यापारस्य च स्वातन्त्र्येण उपस्थितिः तद्वत् व्यक्तेः यदि स्वातन्त्र्येण उपस्थितिः वर्तते व्यक्तेः अनेकत्वात् बहुवचनं तदानीं बहुवचनमेव प्राप्तम् अस्ति एकवचनं न प्राप्तम् अतः विकल्पेन बहुवचनं विधातुम् एकवचनं वा विधातुम् जात्याख्यायाम् एकस्मिन् बहुवचनम् अन्यतरस्याम् इदं सूत्रं नारम्भणीयम् इति लघुशब्देन्दुशेखरे हि नागेशभट्टेन प्रतिपादितमस्ति प्रदीपोद्योते च नागेशभट्टेन अयं विषयः प्रतिपादितः तर्हि इदानीं गोशब्दस्य गोत्वे गो व्यक्तौ च शक्तिः एवं खलु एवम् आगतम् इदानीं गोशब्देन गोत्वविशिष्ट गो व्यक्तेः बोधः भवति अयं बोधः विशिष्टबुद्धिः वर्तते विशिष्टबुद्धिं प्रति विशेषणज्ञानम् आवश्यकं खलु तर्हि गोत्वविशिष्ट गोविषयकबुद्धिं प्रति बुद्धौ विशेषणं किं वर्तते तद्ज्ञानम् आदौ अपेक्षते तर्हि गोत्वज्ञानं यत् प्रथमं भवति तत् गोत्वज्ञानं निरवच्छिन्नं निर्विकल्पकं गोत्वज्ञानं भवति गोत्वनिष्ठा या ज्ञानीया विषयता सा यत्किञ्चित् धर्मावच्छिन्ना न भवति एवं खलु इदानीं विशिष्ट गोत्वविशिष्ट गोविषयकबुद्धिसम्पादनाय विशेषणस्य गोत्वस्य ज्ञानम् आदौ अपेक्षते गोत्वज्ञानम् आदौ विशिष्टबुद्धेः प्राक् यद् गोत्वज्ञानं वर्तते तद् गोत्वज्ञानं कीदृशम् अस्ति निरवच्छिन्नम् अर्थात् गोत्वज्ञानं वर्तते तर्हि ज्ञानीया विषयता या गोत्वनिष्ठा तस्याः विषयतायाः गोत्वत्वम् अवच्छेदकं न भवति कुतः यदि गोत्वत्वम् अवच्छेदकं स्यात् तर्हि इदानीं गोत्वविषयकज्ञाने गोत्वत्वस्यापि भानं स्यात् विशेषणतया तत्रापि पुनः तज्ज्ञानम् आवश्यकं स्यात् तर्हि गोत्वत्वत्वत्वत्वत्व एतावत्पर्यन्तं ज्ञानम् अपेक्षितं स्यात् अतः अनवस्थाप्रसङ्गस्य तस्मात् विशेषणज्ञानं तु अपेक्षते
विशेषण ज्ञानीया या विशेषण निष्ठा विषयता सा निरवच्छिन्ना वर्तते। अतः प्रथमं यज ज्ञानं द्वत्व ज्ञानं भवति तज ज्ञानं निर्विकल्पकम् इति ज्ञानं कथ्यते। अतएव तर्क संग्रहे मुक्तावल्यांच विशिष्ट बुद्धे प्राक् यत् घटत्वादि विषयकं ज्ञानं तज ज्ञानं केवलं निर्विकल्पकं ज्ञानं भवति। अर्थात गोत्वनिष्ठा विषयता यत्किंचित् धर्मावच्छिन्ना न भवति। अतः इदानीं गोत्वं कीदृशं वर्तते? निरवच्छिन्न जाति विशेष रूपं गोत्वं वर्तते। तदवत् आश्रयत्वमपि निर्वच्छिन्न जाति विशेष रूपं आश्रयत्वं वर्तते। अतः इदानीं अखण्डोपाधेः इदमपि एकं लक्षणम् आगतम्, निरवच्छिन्न जाति विशेष रूपत्वं अखण्डोपाधित्वम्। निरवच्छिन्न जाति विशेष रूपत्वं अखण्डोपाधित्वम्। तर्हि अत्रापि आश्रयत्वनिष्ठाया विषयता सा विषयतापि निरवच्छिन्ना वर्तते। अर्थात् तस्याः विषयतायाः अवच्छेदकं किमपि नास्ति। एवञ्च इदानीम् आश्रयत्वं कीदृशं जातं? निरूपकभेदकृतभेदशून्यं निरवच्छिन्न जातिविशेषरूपम् आश्रयत्वं वर्तते। एतादृशम् आश्रयत्वमेव द्वितीया विभक्तिशक्यतावच्छेदकं वर्तते। अतः इदानीं जाति विशेष रूपत्वात् आश्रयत्वस्य एकत्वम्। अतः इदानीं शक्यतावच्छेदक धर्मभेदः न वर्तते। यथा गोत्वस्य जाति रूपत्व इदानीं गोपदस्य गोत्वावच्छिन्ने गवि एका शक्ति वर्तते अनेका शक्ति वा? तर्हि गो व्यक्तीनाम् अनन्तत्वेपि अनन्ताः गोव्यक्तयः वर्तन्ते, किन्तु शक्तिः एका। किमर्थम्? यतो हि शक्यतावच्छेदकं यद् गोत्वं वर्तते तद् गोत्वं जातिरूपत्वात् एकमस्ति। अतः शक्यतावच्छेदक भेदाभावेन शक्यतावच्छेदकस्य अनेकत्वाभावेन शक्तिः एकैव भवति, अनेका न भवति। तदवत् अत्रापि शक्यतावच्छेदकम् आश्रयत्वं वर्तते, तच्च आश्रयत्वं निरवच्छिन्न जातिविशेषरूपम्। जातिरूपत्वादेव आश्रयत्वस्य एकत्वम्। एकत्वं वर्तते चेत् शक्यतावच्छेदकधर्मभेदः न जातः इति कृत्वा इदानीं शक्तिभेदः अपि नास्ति। इदानीं भवतां प्रश्नः आचार्य जाति तद् उप एक बार कह लू मैं उसके बाद। इदानीं आश्रयत्वं निरवच्छिन्न जाति विशेष रूपम् अस्ति इति भवन्तः वदन्तः सन्ति खलु, आश्रयत्वं कुतः जाति इति वक्तव्यम्। तर्हि उच्यते जलत्वं कथं जातिः भवति? इदानीं जातिः किमर्थं स्वीक्रियते? इदं जलम् इति एकाकारानुगत प्रतीति निर्वाहार्थमेव जलत्वजातिः स्वीक्रियते। घटत्वजातिः जलत्वजातिः किमर्थं स्वीक्रियते? इदं जलम् इति एकाकारानुगत प्रतीति निर्वाहार्थमेव जलत्वजातिः स्वीक्रियते। तद्वदेव अयं घटः अयं घटः अयं घट इति एकाकारानुगत प्रतीति सिद्ध्यर्थं घटत्वजातिः स्वीक्रियते। इदानीं तस्याः जातेः सिद्धिः कथं भवति? तर्हि घटपद शक्यतावच्छेदकतया घटत्वजातेः सिद्धिः, जलपद शक्यतावच्छेदकतया जलत्वजातेः सिद्धिः, वायुपद शक्यतावच्छेदकतया वायुत्वजातेः सिद्धि, एवमेव खलु?
अत्रापि द्वितीया पद शक्यतावच्छेदकतया आश्रयत्व जाते है सिद्धि भविष्यति यथा घटत्व जाते है सिद्धि जलत्व जाते है सिद्धि तद्वत् द्वितीया विभक्ति शक्यतावच्छेदकतया आश्रयत्व जाते है सिद्धि भविष्यति अत्रापि आश्रयत्व जाते है सिद्धौ प्रयोजनं वर्तते आश्रयः आश्रयः ग्रामं गच्छति इत्यत्र ग्रामः आश्रयः घटं पश्यति इत्यत्र घटः आश्रयः तर्हि आश्रयः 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 इति एकाकार अथवा फलाश्रयः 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 इति एकाकारानुगत प्रतीति निर्वाहार्थं आश्रयत्वं जातितया अंगीकर्तव्यं तस्याः आश्रयत्व जाते है द्वितीया विभक्ति पद शक्यतावच्छेदकतया घटत्व जातिवत् जलत्व जातिवत् वा सिद्धि भवितुम् अर्हति यथा समवायी कारणतावच्छेदकतया द्रव्यत्व जाते है सिद्धि तदवत् अत्रापि द्वितीया विभक्ति शक्यतावच्छेदकतया आश्रयत्व जाते है सिद्धि अतः आश्रयत्वं निरवच्छिन्न जाति विशेष रूपं तस्मात् जाति रूपत्वात् शक्तेः शक्यतावच्छेदकस्य च आनन्त्यापत्तिः नास्ति अवगतं तर्हि इदानीं द्वितीया विभक्ति शक्यः आश्रयः शक्यतावच्छेदकं च आश्रयत्वं एतावत् पर्यन्तम् आगतं तदनन्तरं सत्यम किंतु इदानीं जाति ही या जाति ही वर्तते तस्याम जातौ या प्रथम इत्युक्ते निर्विकल्पकं यद् ज्ञानम् भवति आदौ यतो हि विशिष्ट बुद्धौ विशेषण ज्ञानम् अपेक्षते खलु तर्हि जाति रूपस्य विशेषणस्य यद् विशिष्ट बुद्धेः प्राग् ज्ञानमस्ति तादृश ज्ञानीया विषयता निर्वच्छिन्ना अस्ति खलु जाति इति उच्यते जाति इति उच्यते तस्यैव फलितार्थकथनं निर्वच्छिन्न जाति विशेष रूपं जातिः इति कथनेनैव निर्वच्छिन्नत्वम् आयाति अत एव मुक्तावल्यां घटत्व विशिष्ट ज्ञानात् प्राग् यतो हि केवलं बोधनाय उच्यते घटत्वम् इत्यस्य ज्ञानं वस्तुतः घटत्वम् इत्यस्यापि न वक्तव्यं घटत्वम् इत्यस्य यद् विशेषणस्य घटत्वस्य ज्ञानं तज् ज्ञानं किं भवति निर्विकल्पकम् अस्ति खलु तर्हि निर्विकल्पकम् इत्युक्ते निष्प्रकारकं तत्र किञ्चित् प्रकारतया घटत्वे भूत्वे वा किञ्चित् प्रकारतया न भासते एवं खलु अतः यदा निर्विकल्पकं ज्ञानं भवति तादृश ज्ञान विषयता निरवच्छिन्न इव भवति सावच्छिन्ना यदि सावच्छिन्ना स्यात् तर्हि निर्विकल्पक ज्ञानस्य विलयापत्तिः यदि निर्विकल्पक ज्ञान विषयतापि सावच्छिन्ना स्यात् तर्हि तज् ज्ञानं निर्विकल्पकम् एव न स्यात् निर्विकल्पक ज्ञानस्य विलयापत्तिः तस्मात् विशेषण ज्ञानं यद् अपेक्षते तद् ज्ञान विषयता निर्वच्छिन्नैव वर्तते अत एव निर्वच्छिन्न जाति विशेष रूपं अखण्डोपाधिः इति उच्यते एव यत्र अनुगता यत्र अनुगताकारा एका प्रतीतिः उपलभ्यते तत्र जातिरपि उपाधिशब्देन व्यवह्रियते किन्तु यत्र अनुगत एकाकारा प्रतीतिः न भवति एक एव पदार्थ यथा आकाशत्वम् आकाशम् एकमेव तर्हि इदमाकाशम् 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 इति प्रतीतिः न भवति आकाशम् तावदेव अतः आकाशत्वम् उपाधिः वर्तते
आकाशत्वम इत्युक्ते शब्द समवायी कारणत्वम अथवा शब्द समवायी कारणतावच्छेदकम, शब्द समवायी कारणतावच्छेदकम आकाशत्वम। आकाशत्वम उपाधि अस्ति किंतु जाति ही नास्ति। किम? अखंडोपाधि जाति ही इत्यनयो हो यत्र अनुगताकार अनुगताकार कारा प्रतीति ही भवति तत्सिद्ध्यर्थम यदि अखंडोपाधि ही जाति वा स्वीक्रियते तदा अखंडोपाधिना साकं जाते हे भेदः न वर्तते। अखंडोपाधि इत्युक्ते जातिरेव। यदा अखंडोपाधे हे जाति रूपत्व न संभवति व्यक्ते हे ऐक्या तदा तत्र केवलं अखंडोपाधित्व व्यवहारः। यथा नित्यत्वे सति अनेक समवेतत्वं, यदि व्यक्ति अनेका व्यक्तयः न सन्ति चेत् अनेक समवेतत्वं न संभवति, तर्हि तत्र केवलं अखंडोपाधि। सर्वे सर्वाः जातयः सर्वाः जातयः अखंडोपाधि रूपेण भवितुम् अर्हन्ति, किंतु सर्वेपि अखंडोपाधयः उपाधयो वा जाति रूपतां न लभन्ते। अवगतम्? हाँ। तर्हि इदानीं आश्रयत्वं शक्यता वच्छेदकम्। तदनन्तरं कर्म संज्ञायाः कानिचित् लक्ष्यानि श्रीमन्तः कौण्डभट्टाः प्रदर्शयन्ति। कुतः चेत् एकवारं घटं करोति, एकवारं पंक्तिं पठन्तु। तत्त्वञ्च अखण्डशक्तिरूपम् अवच्छेदकम् ओदनं पचति इत्यत्र ओदनं पचति इत्यत्र विक्लित्याश्रयत्वात् ओदनस्य कर्मसंज्ञा। ओदनं पचति इत्यत्र पचधात्वर्था वर्तते विक्लित्यनुकूलव्यापारः। तादृशव्यापारजन्यं फलमस्ति विक्लितिः, तदाश्रयः वर्तते ओदनः। अतः ओदनं पचति इत्यत्र पचधात्वर्थ विक्लित्यनुकूलव्यापारजन्यफलाश्रयत्वेन ओदनस्य कर्मसंज्ञा। इदं वस्तुतः उभयसाधारणम् उदाहरणं वर्तते। उभयसाधारणम् इत्युक्ते अन्येषां दार्शनिकानामपि इदम् उदाहरणम् इष्टम्, अस्माकं वैयाकरणानामपि इदम् उदाहरणम् इष्टम्। इतः परं यद् उदाहरणं वर्तते तत्र वैमत्यं वर्तते। तेषां मतं धात्वर्थप्रकरणे मया कौण्डभट्टेन खण्डितम् इति द्योतनाय अग्रिमम् उदाहरणद्वयं वर्तते। अन्यथा कर्मसंज्ञायाः एकम् उदाहरणं प्रस्तूय पुनः उदाहरणद्वयस्य प्रस्तावः किमर्थम् इति प्रश्नः स्यात् खलु। ओदनं पचति इत्यत्र विक्लित्याश्रयत्वेन ओदनस्य कर्मसंज्ञा, कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्तौ ओदनं पचति इति रूपं सिध्यति। अत्र द्वितीया विभक्तेः आश्रय अर्थः, एवञ्च ओदनाभिन्न आश्रयकर्मक विक्लित्यनुकूलो व्यापारः, अयं बोधः भविष्यति। किन्तु घटं करोति इत्यत्र उत्पत्त्याश्रयत्वात् घटस्य, घटं जानाति इत्यत्र ज्ञाधात्वर्थ आवरणभङ्गाश्रयत्वात् घटस्य कर्मसंज्ञा भवति इति उदाहरणद्वयम् अतिरिक्ततया किमर्थम्? तर्हि उच्यते घटं करोति इत्यत्र उत्पत्त्याश्रयत्वेन घटस्य कर्मसंज्ञा भवति, अन्येषां दार्शनिकानां नये क्रीधातोः उत्पत्त्यनुकूलव्यापारार्थकत्वं न वर्तते, अपि तु क्रीधातुः कीदृशः यत्नार्थकः।
व्यापारो भावना सैवोत्पादना सैवच क्रिया क्रियो कर्मकता पत्तेर नहीं यत्नोर्थयिष्यते इति धात्वर्थ प्रकरणे अस्ति खलु। क्रियः अकर्मकता पत्ते, यदि क्रिय धातु हो यत्नः अर्था वर्तते तरी यथा यति प्रयत्ने इति धातु अस्ति प्रयत्नार्थकः तरी यत धातुः सकर्मकः कर्मको वा अकर्मकः वर्तते तदवत् इदानीं यति प्रयत्ने इति धातुवत् यत्नार्थकः क्री धातुः अपि अकर्मकः स्यात् एवं खलु। इदानीं धात्वर्थ प्रकरणे व्यापारो भावना सैव च उत्पादना सैव च क्रिया क्रियो कर्मकता पत्तेर नहि यत्नोर्थयिष्यते नहि यत्नोर्थयिष्य क्रियो कर्मकता पत्तेर अस्य अंशस्य कौण्डभट्टेन व्याख्यान द्वयम् कृतं वर्तते। एकं तु यति प्रयत्ने इतिवत् क्रियः अकर्मकतापत्ते अथवा इत्यनेन द्वितीयः पक्षः द्वितीयः अंशः आरब्धः धात्वर्थ प्रकरणे। तस्य इदानीं प्रसङ्गः नास्ति अतः सः पक्षः त्यज्यते केवलं भवतां स्मरणाय मया इदम् उक्तं। तर्हि अन्येषां नये क्रीधात्वः क्रीधातुः कीदृशः वर्तते यत्नार्थकः सः अर्थः मया खण्डितः इदानीं सः पक्षः मया कौण्डभट्टेन खण्डितो वर्तते इति द्योतनाय घटं करोति इत्यत्र घटस्य उत्पत्ति अनुकूल व्यापार जन्य उत्पत्याश्रयत्वेन घटस्य कर्मसंज्ञा भवति तस्मात् क्री धातुः उत्पत्ति अनुकूल व्यापारार्थक एव वर्तते यत्नार्थकः नास्ति। एवं द्वितीयम् उदाहरणमस्ति घटं जानाति अत्रापि विप्रतिपत्तिः आसीत् घटं जानाति इत्यादौ अन्येषां नये ज्ञाधात्वर्थः केवलं ज्ञानम् अत्र ज्ञाधात्वर्थः ज्ञानं विषयता विषयताश्रयता वा आश्रयत्वं वा न वर्तते अपितु आवरणभङ्गानुकूलो व्यापारः ज्ञाधात्वर्थः कौण्डभट्टस्य अभिप्रेतः। तर्हि ज्ञाधात्वर्थः आवरणभङ्गानुकूलो व्यापारः ज्ञाधात्वर्थ आवरणभङ्गानुकूल व्यापारजन्यं फलम् आवरणभङ्गः स च आवरणभङ्गः स्वरूपसम्बन्धेन घटे वर्तते इति कृत्वा फलाश्रयत्वात् घटस्य कर्मसंज्ञा भवति। भवतां प्रश्नः स्यात् आचार्यः आवरणभङ्गः इत्युक्ते किम् कथम् आवरणभङ्गः भवति अस्ति अथवा जानाति प्रश्नः अस्ति अहं बोधयामि। साङ्ख्यनये अथ च वेदान्तिनान्नये ज्ञानस्य काचित् प्रक्रिया वर्तते सर्वेषु पदार्थेषु शक्तिद्वयं वर्तते आवरणशक्तिः विक्षेपशक्तिः। अयं पदार्थः भवान् भवता चक्षुषा दृश्यते न वा सही सही बोलिएगा झूठ मत बताइए ये दिख रहा है कि नहीं कुतः न दृश्यते यतो हि अस्य पदार्थस्य आवरकम् इदं वस्त्रं वर्तते वस्त्रं आवरणं वर्तते अतः अयं पदार्थः न भवद्भिः द्रष्टुं शक्यते। तर्हि ज्ञानात् प्राक् सर्वेषु पदार्थेषु शक्तिद्वयं वर्तते आवरणशक्तिः विक्षेपशक्तिः। यदा अन्तःकरणम् अर्थात् मन चक्षुरादि इन्द्रियद्वारा विषयदेशं गच्छति तदा अन्तःकरणस्य तदाकाराकारितरूपेण परिणामः जायते यथा भवताम् अन्तःकरणं तत्र अस्ति अत्र ये आपने मोबाइल देखा तो आपका अंतःकरण चक्षुरिंद्रिय के द्वारा आकर के ये विषय देश है ये चतुष्कोणात्मक हो गया। यदा
अन्तःकरणम् अन्तःकरणस्य एतादृशः परिणामः जातः तदा आवरणशक्तेः भंगः भवति। आवरणशक्ति भग्नाश्चेत् घटस्य ज्ञानं जायते, तदा घटः मया ज्ञातः, घटः प्रकाशते, घटः स्फुटतया मया दृश्यते इति व्यवहारः भवति। तर्हि कस्यचित् पदार्थस्य चक्षुरिन्द्रियेण ज्ञानस्य का प्रक्रिया वर्तते? अन्तःकरणं मनः। यदा पदार्थेन साकं चक्षुसन्निकर्षः भवति तदा अन्तःकरणं चक्षुरादि इन्द्रियद्वारा विषयदेशम् आगच्छति। विषयस्य यादृशः आकारः भवति, यदि विषयस्य चतुष्कोणात्मकः आकारः चेत् अन्तःकरणस्यापि चतुष्कोणात्मकः परिणामः जायते। यदि विषयस्य वृत्ताकारः आकारः वर्तते तर्हि अन्तःकरणस्य परिणामः कीदृशः भवति? वृत्ताकाररूपेण। तदा अस्य पदार्थस्य या आवरणशक्तिः वर्तते सा आवरणशक्तिः तया वृत्त्या, तया वृत्त्या इत्युक्ते अन्तःकरणस्य परिणाम एव वृत्तिः इत्युच्यते। अन्तःकरणस्य यः परिणामविशेषः वर्तते सा एव वृत्तिः इति उच्यते। तया वृत्त्या अस्याः आवरणशक्तेः भङ्गः भवति। एवं खलु? तदनन्तरं पदार्थज्ञानं भवति। तर्हि घटं जानाति इत्यादौ घटेन साकं चक्षुसन्निकर्षः यदा जातः तदानीमेव समये अन्तःकरणं चक्षुरादिन्द्रियद्वारा घटदेशं गत्वा घटाकाराकारितरूपेण अन्तःकरणस्य परिणामः जातः। अयमेव परिणामः अन्तःकरणस्य वृत्तिः इति कथ्यते। अनया च वृत्त्या घटगता या आवरणशक्तिः वर्तते तस्याः आवरणशक्तेः भङ्गः जातः। आवरणशक्तिः यदि भग्ना चेत् पदार्थदर्शनं भवति। यावत्पर्यन्तं वृत्तिः वर्तते तावत्पर्यन्तम् आवरणशक्तिः घटादिपदार्थं न आवृणोति। वृत्तिः नष्टा चेत् पुनः आवरणशक्तिः पदार्थम् आवृणोति। अत एव कदाचित् भवद्भिः पूर्वकाले घटः ज्ञातः किन्तु यदि वृत्तिजन्यः संस्कारः दृढः न भवति चेत् तस्य ज्ञातपदार्थस्य स्मरणं न जायते। एवं खलु? तर्हि ज्ञाधातोः अर्थः आवरणभङ्गानुकूलो व्यापारः। आवरणभङ्गानुकूलो स च व्यापारः किं रूपः? छोटू सोच के बोल, वह व्यापार किं रूप है? आवरणभङ्गानुकूल व्यापार किं रूप है? आवरण के भंग माने नाश, आवरण को नाश करने वाला जो व्यापार है वो किम रूप है? एक्यूरेट बता, किम रूप है? अंतःकरण की वृत्ति विशेष रूप है वो व्यापार। किम रूप है? अंतःकरणस्य परिणात्मिका वृत्ति एव आवरणस्य भंगं करोति खलु। तर्हि आवरणभङ्गानुकूलो व्यापारः इत्युक्ते अन्तःकरणस्य या परिणामात्मिका वृत्तिः वर्तते सा वृत्ति एव आवरणभङ्गानुकूलव्यापारतया विवक्षिता वर्तते। एवं खलु? तर्हि यावत्पर्यन्तं वृत्तिः भवति तावत्पर्यन्तम् आवरणस्य भङ्गः भवति। भङ्गः इत्युक्ते नाशः। तर्हि घटं जानाति इत्यादौ ज्ञाधात्वर्थव्यापारवृत्ति अन्तःकरणस्य परिणामात्मिका या वृत्ति तादृशवृत्तिरूपव्यापारजन्यं यत्फलम् आवरणभङ्गः तदाश्रयत्वात् घटस्य कर्मसंज्ञा भवति।
एवं खलु इदानीं एषा नये ज्ञाधातोः आवरणभङ्गानुकूलः व्यापारः अर्थः नास्ति तेषां पक्षतः प्रश्नः एता आवरणस्य भङ्गः कदा भवितुम् अर्हति यदा यावत् पर्यन्तं अन्तःकरणस्य परिणामात्मिका वृत्तिः वर्तते तदा एव अन्तःकरणस्य परिणामात्मिका वृत्ति कदा भवितुम् अर्हति यदा विषयः इन्द्रियसन्निकृष्टः स्यात् तदा एव तर्हि विषयस्य वर्तमानदशायां तु अन्तःकरणस्य विषयाकाराकारितवृत्तिः भवितुम् अर्हति अतः वर्तमानविषयगता या आवरणशक्तिः वर्तते तस्याः शक्तेः वृत्त्या भङ्गः कर्तुं शक्यते किन्तु यदा विषयः वर्तमानः न वर्तते कः विषयः अतीतः विषयः अनागतः विषयः सः विषयः वर्तमानः नास्ति तर्हि चक्षुसन्निकर्षः भवितुम् अर्हति तर्हि अतीतविषयाकाराकारित अन्तःकरणस्य वृत्तिः भवितुम् अर्हति कुतः यदि चक्षुसन्निकर्ष एव नास्ति तर्हि अतीतविषयेन साकं चक्षुसन्निकर्षाभावात् अतीतविषयाकाराकारित अन्तःकरणस्य परिणामात्मिका वृत्तिः भवितुम् नार्हति तस्मात् अतीतं घटं जानामि इति प्रयोगः न स्यात् एवमेव अनागतं घटं ज्ञास्यामि अयमपि प्रयोगः न स्यात् यतोहि अतीतघटगता या आवरणशक्तिः तस्याः शक्तेः भङ्गः न जातः भङ्गः एव न जातः चेत् आवरणभङ्गाश्रयत्वाभावेन अतीतानागतघटस्य कर्मसंज्ञायाः अनापत्तिः तथा च अतीतं घटं जानामि अनागतं घटं जानामि इति प्रयोगस्य उपपत्तिः न स्यात् एतादृशाः प्रयोगाः न स्युः तदा कौण्डभट्टः वदति अतीतानागत विषयादौ अपि ज्ञानजन्यस्य तस्यावश्यकत्वा अर्थात् अतीते अनागते घटेपि ज्ञानजन्य ज्ञान इत्युक्ते तादृश व्यापार व्यापार एव वृत्ति इत्युक्ते ज्ञानम् वेदांत में सांख्य में वृत्ति के लिए भी ज्ञान शब्द का प्रयोग गौण प्रयोग है लेकिन प्रयोग होता है ज्ञान शब्द मुख्य रूप से ब्रह्म के लिए ही प्रयुक्त होता है तथापि उपचारात् वृत्तौ अपि ज्ञानत्व व्यवहारः भवति तर्हि ज्ञानजन्य आवरणभङ्गस्य आश्रयत्वम् अतीते अनागते च विषये घटे स्वीकरणीयम् तदा एव तस्य कर्मसंज्ञा भवितुम् अर्हति अब प्रश्न यदि ये आश्रय ही न हो कोई आश्रय ही न हो तो उसमें मोबाइल रख दीजिए इधर कहिए कि गुरुजी दाहिने साइड में मोबाइल रखिए इधर कोई आश्रय नहीं कहां रखे तो आवरण भंगाश्रयत्वम् इत्यस्य का अर्थः आवरण भंग निष्ठाधेयता निरूपिताधिकरणताश्रयत्वम् आवरण भंगाश्रयत्वम् इत्यस्य का अर्थः यदि कश्चन पदार्थ एव नास्ति अतीतः इत्युक्ते पदार्थः अतीतः घटः नास्ति चेत् अतीतघटे आवरणभङ्गनिष्ठाधेयता निरूपिताधिकरणताश्रयत्वं कुतः वक्तुं शक्येत अनागतघटे आवरणभङ्गनिष्ठाधेयता निरूपिताधिकरणताश्रयः अनागतघटः इति वक्तुं शक्यते यदि तथा शक्यते चेत् नष्टोऽपि घटः घटवान् जलवान् घटे नष्टेपि जलनिष्ठाधेयता निरूपिताधिकरणताश्रयत्वं घटे भवे तथा च घटे नष्टेपि
जलवान घटः इति प्रतीत्यापत्तिस्या। किंतु इयम् प्रतीतिः भवति खलु, हमारे लिए घर आप फोड़ करके और कहो गुरु जी पानी पीजिए, ऐसा कहोगे? तरि लोके तथा व्यवहारः न भवति चेत् इदानीं तस्य आश्रय नास्ति चेत् आवरण भंग निष्ठाधेयता निरूपिताधिकरणताश्रयत्वं कुतः अतीते अनागते वा वक्तुं शक्यते। इदं नैयायिकानां पक्षतः एकः प्रश्नः। तदुपरि पाण्डभट्टः अथवा वैयाकरणः वदति यदि अतीते आवरण भंगाश्रयत्वं न स्वीक्रियेत तथा सति यथा पूर्वं जानामि इत्यस्य स्थाने यथा पूर्वं न जानामि इति प्रयोगस्य आपत्ति स्या। उत्तम जी, हम दोनों पहले से परिचित थे कि नहीं? आपने आप तुम नए हो ना, आप नए हैं ना, डरो मत, बोलो खुशी से। कौन नहीं देखे हैं इसमें? आप नहीं देखे लगता, दृष्टवान। कौन नहीं, कोई ऐसा नहीं है जो ने? हाँ, आप, उन्होंने उत्तम जी से पूछा कि आप गुरु जी को जानता है, जानते हैं? उन्होंने कहा यथा पूर्वम जानामि, मैं जैसे पहले जानता था उसी प्रकार अभी भी जानता हूं। यथा पूर्वम अहम जानामि स्म तद्वत् इदानीम् अपि जानामि इत्यभिप्रायेण यथा पूर्वम् जानामि अयम् प्रयोगः भवति। यथा पूर्वम् जानामि इत्युक्ते अत्र पदार्थानतिक्रमे अव्ययीभावसमासः। यथा पूर्वम् ज्ञानम् अनतिक्रम्य अहम् जानामि, पहले मुझे जैसा ज्ञान था, धोती कुर्ता गमछा वगैरह रख के बीच बीच में बोलते थे, वैसा ही अभी भी मुझे ज्ञान है, थोड़ा भी नहीं भूला हूं, थोड़ा भी लेस मात्र भी नहीं भूला हूं, सबका सब वैसे ही ज्ञान। पूर्व ज्ञान का जब अतिक्रमण जिस ज्ञान में न हो उसको यथापूर्वम जाना भी। यथापूर्वम चित्ते यथा शब्दस्य चत्वारः अर्थः अव्ययीभाव समासे दर्शिता खलु, तरी योग्यता विप्सा पदार्थानति वृत्ति सादृश्यानि यथार्थः। तरी अत्र पदार्थानति क्रमे अव्ययीभाव समासः वर्तते। पूर्व ज्ञानम् अनतिक्रम्य यथा पूर्वं जानामि इति प्रयोगः। इदानीं यदा पूर्व ज्ञानम आसीत तदा घटस्य पूर्व ज्ञानम, पूर्व ज्ञानम आसीत तरी पूर्व काले घटः विद्यमानः आसीत तेन घटेन साकं यदा चक्षुसन्निकर्षः जातः तदा घटाकाराकारित वृत्तिः अन्तःकरणस्य वृत्ति जाता, तदनन्तरं घटः ज्ञातः। इदानीं षड्मासानन्तरं सः घटः उपस्थितः नास्ति, तरी अनुपस्थितेन घटेन साकं चक्षुसन्निकर्षः भवितुम् अर्हति। यदि चक्षुसन्निकर्षः न जातः तरी अनुपस्थित घटाकाराकारित अन्तःकरणस्य वृत्ति अपि न उदिता। वृत्ति यदि न उदिता चेत् इदानीं अन्तःकरणस्य या आवरणशक्तिः वर्तते तस्याः शक्तेः नाशः न जातः। न जातश्चेत् प्रयोगः इष्यते यथा पूर्वं घटम् अहं जानामि, इदानीं प्रयोगः स्यात् यथा पूर्वं घटम् न जानामि, यतो हि या आवरणशक्तिः वर्तते सा अस्ति, अतः ज्ञानं न स्यात् अज्ञानम् एव स्यात्, तर्हि घटः अज्ञानविषयः स्यात् न तु वृत्तिरूपज्ञानविषयः घटः स्यात्। एवञ्च यदि अतीते अनुपस्थिते घटादौ आवरण भंगाश्रयत्वं यदि नाश्रियते तथा सति यथा पूर्वं न जानामि इति प्रयोगस्य आपत्ति स्यात्। कस्य प्रयोगस्य स्थाने?
यथापूर्वम जानामि इत्यस्य स्थाने यथापूर्वम न जानामि इति प्रयोगस्य आपत्तिः स्यात्। यदि अतीत अनागत विषयादौ अपि आवरण भंगाश्रयत्वम् अंगीक्रियते चेत् इदानीं घटः अनुपस्थितः वर्तते तथापि तत्र आवरण भंगाश्रयत्वं स्वीक्रियताम् आवरण शक्तेः नाशः जातः चेत् घटस्य अज्ञानं न वर्तते अज्ञान शक्तिः निवृत्ता घटः ज्ञातः अतः यथापूर्वं जानामि अयमेव प्रयोगः स्यात् यथापूर्वं न जानामि इति प्रयोगः न स्यात्। लेकिन प्रश्न वही है कि ठीक है हम स्वीकार कर ले प्रयोग की आपत्ति है लेकिन जो विषय है ही नहीं उसमें आश्रयत्व कैसे मान सकते। युक्ति सहस्रेणापि प्रयोगानुपपत्ति सहस्रेणापि घटा पटयितुं न शक्यते। 1000 प्रयोग की अनुपपत्ति हो जाए और गिलास को कहो गुरुजी ये बाइक है इस पे चढ़ के चले जाइए नहीं तो इसको अगर आप बाइक नहीं मानेंगे तो रामेण इस प्रयोग की सिद्धि नहीं हो पाएगी रामात इस प्रयोग की सिद्धि नहीं हो पाएगी तो क्या इसको कोई भी व्यक्ति बाइक मान लेगा मान लेगा। घट को कोई पट समझ करके उड़ने लगेगा उड़ेगा। तो अनुपपत्ति सहस्रेणापि घटः पटयितुं न शक्यते तरी प्रयोगानुपपत्ति ही वर्तते प्रयोगस्य आपत्ति ही वा वर्तते तावता यः विषयः अनुपस्थितः तत्र अधिकरणता कथं स्वीकर्तुं शक्यते। निराधिष्ठानक आधेयः न भवति तादृशः कोऽपि आधेयः न प्रसिद्धः यस्य अधिष्ठानम् अप्रसिद्धं स्यात्। यदि उसका अधिष्ठान ही अप्रसिद्ध हो तो ऐसा कोई आधेय है नहीं हो। अरे वैयाकरणानां उपरि एकः महान प्रश्नः वर्तते यत् आश्रयः इदानीं अधिकरणमेव नास्ति चेत् तत्र आधेयः कथं स्थातुं शक्नोति। तदा वैयाकरणः वदति नैयायिकं प्रति यदि हम दोनों विचार कर रहे हैं और दोनों की एक ही समस्या हो जाए इधर हम दोनों इधर बैठे ऐसी कल्पना करो इधर हम आप भी बैठे इधर मैं भी बैठा और चारों तरफ से टेबल लगा दिया जाए हमने आपसे प्रश्न किया कि तुम निकलोगे कैसे निकलना तो मुझे भी है रात भर यहां भोजन वगैरह चाहिए कि नहीं तो हमने आपसे प्रश्न किया कि आप निकलेंगे कैसे सब किवाड़ी वगैरह बंद है तो आप मुझसे कैसे क्या कहेंगे जैसे आप निकलेंगे वैसी हम निकलेंगे भाई ये समस्या तो आपकी भी है। तरी ऐसा नए ज्ञान विषयता ज्ञान धात्वर्था वर्तते तेसान नए भी अतीत घटे विषयता श्रेयत्वम नास्ति विषयता श्रेयत्वम इत्यस्य अपि अर्था विषयता निष्ठा धेयता निरूपिताधिकरणता श्रेयत्वम घटाभावः यः घट एव नास्ति तत्र घटाभावस्य प्रतियोगिता स्थातुं घटे शक्नोति घटाभावस्य प्रतियोगिता कुत्र अस्ति घटः अविद्यमानः चेत् प्रतियोगिता श्रेयत्वं घटे वक्तुं शक्यते तत्र न शक्यते। तर्हि यः घटः नष्टः तत्र ज्ञान विषयता आश्रयत्वे नैव तेषां नये घटस्य कर्मसंज्ञा वक्तव्या खलु ज्ञान विषयता आश्रयत्वम् अतीते घटे वक्तुं शक्यते ज्ञान विषयता अतीते घटे भवद्भिः नैयायिकैः अंगीक्रियते न वा अनागत घटे ज्ञान विषयता अंगीक्रियते न वा कया रीत्या अंगीक्रियते भवन्तः कथयन्ति ज्ञानस्य कृते विषयस्य उपस्थिति न अपेक्षते। किसी का अगर ज्ञान करना हो तो व्यक्ति और पदार्थ उपस्थित ही हो ऐसा जरूरी नहीं है। माताजी का पिताजी का स्मरणात्मक ज्ञान हुआ इसका मतलब वो उपस्थित नहीं है। आंख बंद कीजिए पूरे गांव का दृश्य स्मृत हो जाता तो क्या वो विश्वविद्यालय में गांव की उपस्थिति आवश्यक है। अतः इदानीं
ज्ञान विषयता यथा भवद्भि अतीत अनागत घटादौ स्वीक्रियते तथा च अतीतं घटं जानामि अनागतं अर्थात भविष्यन्तं घटं जानामि इति प्रयोगः भवद्भि क्रियते तदवत् अस्माभि आवरण भंगाश्रयत्वमपि अतीते अनागते घटे स्वीकरिष्यते। बात समझ में आई नहीं आई? कह भैया रुको, नहीं आई कि ने कहा रुको रुको रुको, हमेशा जो है अनुकरण मत किया करो। अरे हम कर सकते हैं तुम नहीं कर सकते हो, कुतः तरही ज्ञान विषयता अतीत काल रूपा वर्तते। ज्ञान विषयता की दृष्टि अस्ति विषयतायाः काल रूपत्वं प्रतियोगितायाः काल रूपत्वं तरी सर्वेपि पदार्थाः काले भवन्ति न वा भवन्ति खलु कालेन अवच्छिन्न एव सर्वः पदार्थः वर्तते अस्ति न वा एतत् कालावच्छेदेन एतत् कालावच्छेदेन एतत् कालावच्छेदेन उच्यते न वा। अतः ज्ञान विषय अतीत घटे विद्यमाना या ज्ञान विषयता सा विषयता अतीत काल रूपा वर्तते। तस्मात् कालस्य नित्यत्वेन विद्यमानत्वात् इदानीं अतीत काले सा विषयता अस्ति इति वक्तुं शक्यते। किंतु भवन्तः आवरण भंगः काल रूपः इति व्याख्यातुं न शक्नुवन्ति। कुतः? ज्ञान विषयतापि भावरूपा कालः अपि भावरूपः उभयोः भावरूपत्वेन ऐक्यम् आपादयितुं शक्यते। किंतु आवरण भंगः अभावरूपः कालः भावरूपः तर्हि भावाभावयोः ऐक्यम् आपादयितुं न शक्यते। तस्मात् मनमते अतीत अनागत घटादौ अपि ज्ञान विषयत्वं वक्तुं शक्यते। त्वन्मते आवरण भंगस्य अभावरूपत्वेन अभाव भावयोश्च भेदात् आवरण भंगस्य काल रूपत्वं अंगीकृत्य अनागत घटे अतीत घटे वा तस्य आश्रयत्वं त्वया वक्तुं न शक्यते इत्यरुचेः कौण्डभट्टः द्वितीयं सिद्धांतं आह सत्कार्यवाद सिद्धांतोपगमात् बा नहीं है सत्कार्यवाद सिद्धांतोपगमात् बा सत्कार्यवाद सिद्धांतः अत्र स्वीक्रियते सः सिद्धांतः श्वः निवेदयिष्यते पञ्चवादनं जातमस्ति महोदय। आकाशं जानामि इति कथं भविष्यति तर्हि? आकाशेन सह तु आवरणभङ्गः न भविष्यति, आकाशस्य प्रत्यक्षेण ज्ञानं न भवति इत्यतः तर्हि तेन सह कथम् आवरणभङ्गः स्वीकरिष्यति? इदानीम् आकाशं जानामि इति प्रयोगः अस्ति खलु, आकाशस्य कीदृशं ज्ञानम् अपेक्षते भवतां? प्रत्यक्षज्ञानं न सम्भवति, आकाशस्य प्रत्यक्षज्ञानं न सम्भवति। कुतः प्रत्यक्षज्ञानं न सम्भवति इत्युक्ते यत्र उद्भूतरूपवत्त्वं भवति तदवता पदार्थेन साकमेव चक्षुरादि इन्द्रियाणां सन्निकर्षः भवितुम् अर्हति। अतः आकाशं जानामि इत्यादौ आकाशे शाब्द विषयता अनुमिति विषयता अथवा उपमिति विषयता व्यापकत्वेन भवतु, प्रत्यक्ष विषयता एव ज्ञानमेव अपेक्षते खलु, तदर्थं प्रत्यक्ष ज्ञानमेव सर्वेषां पदार्थानां प्रत्यक्ष ज्ञानमेव भवति इति तु न। अथवा आकाशं जानामि अयं प्रयोगः घटाकाशं जानामि इत्यभिप्रायेण
अयम प्रयोग कृतो वर्तते यतो हि घटाकाशेन साकम घटाकाशेन साकम यतो हि उपाधि भूतेन घटेन सह चक्षुसन्निकर्षः जातः अतः उपहितेन आकाशेन अपि सह चक्षुसन्निकर्षः अस्ति इति मत्वा घटाकाशाभिप्रायेन आकाशं जानामि इति प्रयोगः एवं खलु साधु ऐसे पूछा कीजिए। अस्तु प्रार्थनया कक्षायाः समाप्तिः। शान्ति शान्ति हि ओम नमस्तु। ॐ यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपांतां शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्।